पदे राम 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 श्री राम नाम संकीर्तन की जय। गोपिका जीवन स्मरण गोविंदा गोविंदा जय जानिकांत स्मरण जय जय राम राम। हर नम पार्वती पदे हर महादेवा सिद्धि विनायक स्वामी की जय। आंजनेय स्वामी की जय। सद्गुरु महाराज की जय। सर्व साधु मंडली की जय। प्रहलाद नारद पराशर पुंडरीक व्यास अंबरीश शुक शौनक भीष्मदाल्प्यान् रुक्मांगद अर्जुन वसिष्ठ विभीषणादीन पुण्यानिमान परम भागवतान् स्मरामि। सीता लक्ष्मण भरत शत्रुघ्न हनुमत समेत श्री रामचंद्र परब्रह्मणे नमः। ஸ்ரீயப்பதியான சீதாராமுடைய பூர்ண அனுகிரக விசேஷத்தினால் நடந்து வரக்கூடிய இந்த சப்தாக முறையில் இந்த மூலப்பராயண யஜ்ஞத்தில் நாம் ஏற்கனவே பரத யோகேஸ்வர சரித்திரத்தோடு பூர்த்தி பண்ணியிருக்கோம். 5வது ஸ்கந்தத்தில் பரத யோகேஸ்வர சரித்திரத்தோடு பூர்த்தி பண்ணியிருக்கோம். 14வது அத்தியாயத்தோடு பூர்த்தி பண்ணியிருக்கோம். இப்போ 15வது அத்தியாயம் 5வது ஸ்கந்தம் 15வது அத்தியாயம் இப்போ பாராயணம் பண்ணோம். अथ पंचदशोऽध्यायः श्रीमद्भागवते पंचमस्कन्धे अथ पंचदशोऽध्यायः श्रीसुगवाच भरतस्यात्मजः सुमतिर्नाम अभिहितो यम् ऊह भावः केचित् पाखण्डिनः ऋषभपदवीम् अनुवर्तमानं चाणार्याम् अवेद समां नादाम् देवतां स्वमणीषयः पापी अस्यां खलु कल्पयिष्यन्ति तस्मत्प्रत्यसेनायां देवता अजिन्नाम पुत्र अभवत् अदा सूर्यां तत्तनयो देवत्यं नस्ततः देवमत्यं सदः परमेष्टिः तस्याः सुवर्चलायां प्रदीह उपजातः य आत्मविद्याम् आख्याय स्वयं संसुप्तो महापुरुषमानसस्मार प्रदिहत स्वर्चलायां प्रतिहत्रादयस्त्रय आसन् इज्जाहो विदाः सोणवः प्रतिहतः स्तुत्याम् अजबुमाणौ अजनिषादां भूम्नः ऋषिकुल्यायाम् उद्गितस्ततः प्रस्तावो देवकुल्यायां प्रस्तावान् नियुत्सायां हृदय च आसीत् विभुर्विभो रद्यां च प्रदर्शेन तस्मान्नक्त आहुत्यां चक्नेः नक्ताक्त् त्वदिपुत्रः कयोः राजर्षि प्रबर उदारश्रवा अजायत साक्षात् भगवतः विष्णु जगत्री रक्षिषया गृहीत सत्वस्यं कालः आत्मवत्वादिलक्षणेन महापुरुषधाम प्राप्तः सवै स्वधर्मेण प्रजापालन पोषण प्रेरण उपलालन अनुशासन लक्षणेन इज्यादिना च भगवती महापुरुषे फलावरे ब्रह्मणे सर्वात्मन अर्पितं परमार्थलक्षणेन ब्रह्मवित्त चरण अनुसेवया आवादित भगवत भक्ति योगेन चापेक्षणसः परिभाविता उपरदानात्म्य आत्मनि स्वयं उपलभ्यमान ब्रह्मात्मा अनुभवो अभि निर्विमाणः एवावनिम् अशुकुवत् दस्यमां गादां पाण्डवेय पुराविद उपगायन्ति गयं प्रभकः प्रदियादि कर्मभिर यज्वाभिमानी बहविद्धर्मगुप्ता समागतश्रीः सदसस्पतिः सदां सत्सेवक अन्यः भगवत्कलामृते यमप्यसिञ्चन् वरयः मुदा सदिः सत्याशिषो दक्षकन्याः सरिद्भिः यस्य प्रधानं दुदुहे तरा आशिषः निराशिषो गुणवत् सस्नुदोदाः सन्तांश्च कामस्य च यस्य कामान् दुदुहुराजहुरुर्हदो बलिं तपः प्रत्यञ्चिता यदि धर्मेण विप्राः यदाशिषं षष्ठमंसं परेत्य यस्यात् परे भगवान् अत्परात्मा महोनिः मात्यत् वरुसोमवीदे श्रद्धा विशुद्धा चल भक्ति योग समर्पित ज्याबलम् आजहार यत्प्रीणनात् बर्हिषि देवदिव्यंग मनुष्य वीरुतृणम् आविरिञ्च्यात् प्रेयत सत्यः सखः विश्वजीवः प्रीतः स्वयं प्रीतिमहत् गयन्त्याम चित्रतः सुमतिर् अवरोधन इति त्रयः पुत्रः बभूवस्य चित्ररथात् ऊर्णायां सम्राट् अजनिष्ठ तद उद्गलायां मरिचिर् बिन्दुमत्यम बिन्दुमान् उदपत्यत तस्मात् सरखायां मरुनाम अभवन् मदो सुमनसि वीरव्रतस्ततः भोजायां मन्तु प्रवन्तः चक्ष्यादेः मन्तः सत्यायां भवनस्ततः दूषणायां अजनिष्ठ
तष्टर्विरोचनायाम विरजः विरजस्य सदचित् प्रवरं पुत्र सदम कन्या च विशुच्यां किल जातं तत्रायं श्लोकः प्रयव्रतं वंशविमं विरजश्चर्मोद्भवः आहुरत्य अत्यलम कृत्यां विष्णुः सुरगणं यथा इति श्रीमद्बाहुदी महापुराणे परमहंस संहितायां पंचम स्कंदे प्रियव्रत वंशानुकीर्तनम नाम पंचदशाध्यायः। श्री हरे नमः शरण शरण नमः गोविका चरण स्मरण गोविंद गोविंद आंजनेय स्वामी की जय। जय जानिकांत स्मरण जय जय राम राम आंजनेय स्वामी की जय। अध षोडशोऽध्यायः राजोवाच उक्तस्त्वया भूमण्डलायाम् अविशेषो यावदादित्यस्तपदि यत्र चासौ ज्योतिषां गणेशचन्द्रमा वा सह दृश्यते तत्रापि प्रियव्रतरथचरणपरिगावदैः शब्दभिः शब्दसिन्धव उपक्लुप्तः यतः एतस्याः शब्दत्येव विशेषं विकल्पस्त्वया भगवन् खलु सूचितः एतदेव अखिलमहं माणदोः लक्षणतश्च सर्वं विजिज्ञासामि। भगवतो गुणमये स्थूलरूपहावेशितम मनोः शकुने अभि सूक्ष्मतम आत्मज्योतिषी परे ब्रह्मणि भगवति वासुदेवाख्ये शमम् आवेशितम तदु हैतत् उदहस्याम् अनुवर्णयितुम् इति। ऋषिर्वाच न वै महाराज भगवतो माया गुणविभूतेः काष्ठं मनसा वचसा वा आदिगन्तुमलं विबुधायुषापि पुरुषस्तस्मात् प्राधान्येनैव भूगोलविशेषं नामरूपमाणलक्षणतो व्याख्यास्यामः। यो वायं वीत्रिवः कवलय कमलकोशाभ्यन्तर अन्तर्कोशो नीलयोजन विशालः समवर्तुलो यदा पुष्करपत्रं यस्मिन् वर्षाणि नवयोजनसहस्रायाम् सहस्रयामान्यष्टभिर्मध्याता गिरिभिः सुविभक्तानि भवन्ति येषां मध्ये इलाव्रतम नामप्य अन्तर्वर्षम् यस्यः नाप्याम् अवस्थितः सर्वदा सौवर्णः कुलगिरिराजो मेरुद्विभायाम् असमुन्नाहः कर्णिकाभूतः कपलया कमलस्य मूर्तनिः त्वात्रिंशत् सहस्रयोजन विदतोन्मूले षोडशसहस्रं तावत् अन्तर्भूम्यां प्रविष्टः उत्तरोत्तरेण इलाव्रतं नीलस्वेदः शृङ्गवानिति त्रयो रंजक हिरण्मय कुरुणाम वर्षाणम मध्यादाकिरयः प्राहायदा भवयदः शारोदावतयो ते सहस्रप्रथम एकैकशः पूर्वस्मात् उत्तरो दशांशाधिकांशेन दैर्घ्य एव हर्षन्ति एवं दक्षिणेन इलाव्रतं निषतः हेमकूटः हिमालयः इति प्राहायदा यदा नीलादयो अयुधयोजनोत्सेद हरिवर्ष किंपुरुष भारतानां यतः संख्यं तदेव इलाव्रतम् अपरेण पूर्वेण च माल्यवत् कंदमादना पंदमादना नीलं निषदायदौ ते सहस्रमं प्रप्रददुः केदमालपत्रास्पयोः सीमानं विदताते मन्त्रमेर्मन्त्रः सुवर्स्वः कुमुदः इत्यायुधयोजनं विस्तारुन्नाः मेरोश्चतुर्दशम् अवष्टम्बगिर्य अवक्लुप्ताः चतुष्वेदेषु चोदजम्बू कदम्बन्यकुलदश्चत्वारः पादवप्रवरः पर्वतः केतवः युवादिं सहस्रयोजनोन्नाः तावत् विडभविततयः शतयोजन परिणाहाः हरदा चत्वारं वयोमत् वृक्षरसं मृष्टजल यत्त्वस्पर्शिनम् उपदेवगणः योगेश्वर्याणि स्वाभाविकानि भरतशभबलधारयन्ति देवोद्यानानि च भवन्ति चत्वारि चन्दान्तरं चैत्रतम पैप्राजकम सर्वतोपत्रमिति येषु अमरपरिवृतः सहस्रललामयूतपयुतय उपदेवगणैरुपगीयमानं महिमानः किलः के विहरन्ति मन्त्रोत्सङ्ग एकादशशतयोजनोत्सङ्ग देवचूदकिर्सरसो गिरिशिखरस्थूलानि फलानि अमृतकल्पानि वदन्ति तेषां विषीयमाणानाम् अधिमधुरसुरभिः सुगन्ति बहुला अरुणरसोदेन अरुणोदा नाम नदी मंदरगिरी शिखरान् निपतन्ति पूर्वेण इलाव्रतम् उपप्लावयति यत् उपजोषणात् पपान्य अणुचरिणम अपुण्यचन वधूनाम् अवयवस्पर्श सुगन्ध बाधो रसयोजनम समन्तात् अणुवासयति एवं जम्बुफलानाम् अत्युच्च निपात विशीर्णानां मनस्ति प्रायाणाम्
इवकाय निपाणम रसेनः जम्बुनाम नदी मेरुमंदर शिखरात् 5 योजनात् अवनिदले निबदन्ति। एवं जम्बुफलानाम् अत्युच्च निपात विशीर्णार्णाम् अनस्ति प्रायाणाम् इवकाय निपाणम रसेन जम्बुनाम नदी मेरुमंदर शिखरात् 5 योजनात् आवनिदले निबदन्ति। दक्षिणेन आत्मानं यावदिलावृतम् उपस्यन्तयति तावत् उभयोरपि रोधसौर्या मृत्तिका तत्रसेन अणुविद्यमान वायुवर्क संयोग विभागेन सदा अमरलोकाभरणं जाम्बुनतम नाम सुवर्णम भवति। यदुः पावः विबुधातयः सह युवतिभिर्मुकुट खड्ग खडिसूत्राद्याभरण आभरणरूपेण कलुः धारयन्ति। यस्तु महाकदम्बः सुबाष्प निरुडो यस्तस्य कोडरेभ्यः विनिषुदा पंचयाम परिणाहः पंच मधुदारः सुबाष्प शिखरात् पतन्त्यो अवरेण आत्मानं इलावृतम् अनुमोदयन्ति। या हि उभयुञ्चानानां मुखनिर्वासितो यायुः समन्तात् शतयोजनम् अनुवासयति। एवं कुमुद निरुडो य सदवल्सो नामः पडस्तस्य स्कन्धेभ्यः नीचीनः पयोदति मधुकृत कुदान्नात्यम्ब अंबरसय्यासन आभरणादयः सर्व एव कामतुः नतः कुमुदाक्रात् पदन्तस्तम् उत्तरेण इलावृतम् उपयोजयन्ति। यान् उपजुषाणानमन् कदाचित् तभिः प्रधानम् बलिबलितं क्लमस्वेदगदौर्गन्त्य जरामयं मृत्युसिदोष्ण वैपर्योपसर्गादयस्तापविशेषा भवन्ति यावज्जीवम् सुगम निरतिशयमेव। खुरंग खुरल कुसुम्ब वैकंगत्रिकूट शिशिर पतंग रुचिक निषद श्रीनिवास कपिल संग वैतुर्य चारुति हंस श्रवणाग नाग कालांचरणार्ग नारदादयो विंशति गिरयो मेरह कर्णिकाया एव केसर बूदा मूलदेशे परित उपक्लुप्तः चडर देवकूडौ मेरुमं पूर्वेण 18 योजन सहस्रम उदकायतौ ते सहस्रम पृथुतुंगौ भवतः एवं अपरेण पवनं भार्यात्रौ दक्षिणेन कैलास करवीरौ प्राह यथापेवम् उत्तरत श्रृंगी त्रिशृंगं महरा अष्टभिर्यैतैः परिस्ततो अग्निरिवः परितश्चहस्ते काञ्चनगिरिः मेरुर्मुत्तनि भगवत आत्मयोनिर्मध्यद उपक्लुप्तम्। पुरीं 5 योजन साहस्रीम चम चतुरश्रम साधुकंबे में वदन्ति तामणि परितः लोकबालानाम् अष्टानाम यदा दिशम यदा रूपं तुरीयमानेन पुरो अष्टौ उपक्लुप्ताः। श्री हरे नमः शरण नमः गोपिका जीवनस्मरण गोविंद गोविंद। अथ 17 श्रीशुकुवाच तत्र भगवत साक्षात् यज्ञलिंगस्य विष्णुविक्रमद वामपदाङ्गुष्ठ नखनिर्पण्ण उत्पाण्ड कटाह विवरेण अन्तःप्रविष्ट या बाह्य जलधारा तच्चरण पंकज बणेजन अरुण किंजल्क उपरंचित अखिल जगत कमल उपस्पर्शनामला साक्षात् भगवते पदित्या अनुपलक्षितं वचो अविधीयमान आदिमहदा कालेन यः सहर्षोपलक्षणेन दिवः मुत्तन्यवदतार यतत् विष्णुपदमाहुः यत्र भावपीरव्रतः उत्तानपाधिः परमबाहवदः स्मत्तुकुलदेवदा चरणरविन्दोदकं विधि याम् अणुसवणम् उत्कृष्यमाणं भगवद्भक्तियोगेन दृढम कृत्यमाणान्तर्हृतय औत्कण्ठे व्यवसा अमृतलोचनं युगलकुट्मलं विकलितामल बाष्पकलया अभिव्यज्यं माणरोमफलक कुलुहो अधुनाभि परमादरेण शिरसा विपत्ति तदशब्दः ऋषयस्तत्र प्रभावाभिज्ञायां ननुः तपस आत्यन्तिः सिद्धिरेतावधि भगवतिः सर्वात्मनिः वासुदेवी अनुवरद भक्तियोग लाभे नैव उपेक्षितान् यत्तात्मगतयो मुक्तिमेवा कथं मुमुक्षवैवः स बहुमानम् आद्यापि जडाजुरेर्वुद्वहन्ति अदो अनेक सहस्रकोटि विमान अनेक संकुल देवयानेन अवतरन्ति मण्डलम् आवाद्य ब्रह्मसदने निपतति। तत्र चतुर्था विद्यमानः चतुर्भिर्नामभिश्चतुर्दशम् अविस्पन्दन्ति
नद नदीपतिं एव अभिनिवशति सीतालखनन्तः चक्षुर्पत्रेदि सीधातुः ब्रह्मसदनात् केसराचलादिगिरिः शिखरेभ्यः अधो अधः प्रश्रवन्ति गन्धमातरमुत्तसु पतित्वान्तरेण तत्र स्ववर्षं प्राच्यां दिशि सारसमुद्रम् अभिप्रविशति एवं माल्यवत् शिखरान् निष्पतन्ति तदो अनुबलदवेक केतुमालम् अभिचक्षुः प्रदीच्यां दिशि सरित्पदिं प्रविशति पत्र चोत्तरतः मेरुशिरसो निपतिता गिरिशिखरात् गिरिशिखरम् अधिहाय शृङ्गादवस्यन्तमाना उत्तरंस्तु उरुन्नपित उदिच्यां दिशि जलधिम् अभिप्रविशति तदेव अलखनन्तः दक्षिणेन ब्रह्मसदनात् बहूनि गिरिकूटान्यतिक्रम्य हेमकूटान् अधिरवसतररंहस रुडयन्ति भारतमपि वर्षं दक्षिणस्यां दिशि जलधिम् अभिप्रविशति यस्यां स्नानार्थं चागच्छद पुंस पदे पदे अश्वमेधं राजसूयादीनां फलं न दुर्लभम् इति अन्यच नदनत्यश्च वर्षे वर्षे सन्ति बहुशः मेर्वादिगिरि दुहितर सदसः तत्रापि भारतमेव वर्षं कर्मक्षेत्रम् अन्यान्य अष्टवर्षाणि स्वर्गिनाम पुण्यशेषो उपभोगस्थानानि बहुमानि स्वर्गपदानि व्यपदिशन्ति येषु पुरुषाणाम् 5 पुरुषायुर्वर्षाणां देवकल्पानां नागायुध प्राणानां वज्रसंहरण बलवयो मोदं प्रमुदित महासौरदं मिथुन व्यवाय अववर्ग वर्ष तदैक गर्भं कलत्राणां तत्र तु त्रयदायुग सम कालो वर्तते यत्र देवपदयः स्वैः गणैः विहितं महार्कणः सर्वत्र कुसुमस्तबग फलकिसरयन् श्रियाम् आनंद्यमान विडब लदा विडबिर उपसुंबमान रुचिर गणन आश्रमायतन वर्षगिरी द्रोणिषु ततः चामड़ जलाशयेषु विगच विविध नववर्ण रुखा मुदित राजहंस जलकुक्कुड कारण्डव सारस चक्रवाहादिभिर् मधुकर निखराकृतिभिर् उपक्रूजितेषु जलक्रीडादिभिर् विचित्र विनोदैः सुललित सुरसुंदरेण कामकलिल विलासं हासलीला अवलोक कृष्ण मनोदृष्टय स्वैरं विहरन्ति नवस्वविवर्षेषु भगवन्नारायणो महापुरुष पुरुषाणां तदानुग्रहाय आत्मतत्त्व व्यूहेन आत्मनात्याभि सन्निधीयते यदा भगवान् भवहयगे भगवान्नः अन्यस्तत्रापरो निर्वसति भवान् जः साप निर्मिक्तः यत्प्रवेक्ष्यतः स्त्रीभावस्तत् पश्चात् वक्ष्यामि भवानीनाथः स्त्रीगण अर्पुत सहस्रैः अवरुध्यमानो भगवतः चतुर्मूर्ते महापुरुषस्य दुर्याम तामसी मूर्तिं प्रकृतिमात्मनः संघर्षण संज्ञाम् आत्मसमाधिरूपेण सन्निधाप्यैतत् अभिगृह्णन् भव उपदावति श्री भगवानुवाच ओम नमो भगवते महापुरुषाय सर्वगुण संख्यानाय अनंताय अव्यक्ताय नमः इति भजे भजन्यारणपाद पंकजम बहस्य कृष्णस्य परंपराय नमः भक्तेश्वरम भाविदबोध भावनम भवाभहं त्वम भवभावमीश्वरम न यस्य माया गुणचित्तवृत्तिभिर्निरीक्षतो ह्यन्वपिर्दृष्टिरज्यते ईश यदा नो अजितमञ्जुरं हसाम कस्तं न मञ्जेतः जिगीषुरात्मनः असदृशो यः प्रतिवादि माय्यः शिवेव मात्वासपाद वदाम्र लोचनः नाहवत्वो अर्खण ईशिरे ह्रिया यत्पादयो स्पर्शन दर्शितेन्द्रियः यमोहरस्य स्थितिजन्म संयमम् त्रिभिर्विहीनं यमनन्तं ऋषयः न वेदः सिद्धार्थविवः क्वचित् स्थितं भूमण्डलं मूर्तसहस्रतामसु यस्याद्यासित् गुणविग्रहो महान् विज्ञानधिष्ण्यो भगवान् अज किल यत्सम्भवाहं त्रिपदः स्वतेजसा वैकारिकं तामसमैन्द्रियं सृजे एतेव यस्य वशे महात्मनः स्थिता सकुन्ता इव सूत्रयन्त्रिताः महानखं वैकृत तामसेन्द्रियाः सुजाम सर्वैः यतनग्रहादितं यन्निर्मितं यकर्ह्यभिः कर्मपर्वणिः मायां जनो अयम गुणसद्गमोहितः न वेद निस्तारणयोगमञ्जसा तस्मै नमस्ते बलयोदयात्मने श्री हरे नमः शरण नमः गोपिकाचरणस्मरण गोविन्द गोविन्द अदाष्टादशोऽध्यायः शेषोवाच तदा च वत्रश्रवा नाम धर्मसुदस्तत्कुलपतयः पुरुषः वत्रास्वर्षे
साक्षात् भगवतः वासुदेवस्य प्रियां धर्ममयम् हयशेष अभिधानम परमेण समाधिनः सन्निधाप्येतम अभिगृह्णन्त उपधावन्ति तत्र शवशौचः ओं नमो भगवते धर्माय आत्मविशोधनाय नमः इति अहो विचित्रं भगवद्विशेषतं ग्रन्थं जनायमहि मिषन् पश्यति ध्यायन् असत्यार्हि विकर्म सेवितं निहृत्य पुत्रं भद्रम सज्जि विशति वदन्ति विश्वं कवयः स्म न स्वरं पश्यन्ति चात्यात्मविदा विवश्चितः तथा विमुह्यन्ते दवाचमायः स्वल्पे स्मितं कृत्यमजं नदस्मितं विश्वद्भवस्थान विनिरोध कर्मते सहत्र अंगीकृतम् अप्याभावरतः युक्तं नक्षत्रं त्वयि कार्यकारणः सर्वात्मनि वेदरिक्तच्च वस्तुतः वेदान् युगान्ते तमसः तिरस्कृतान् रसादलात्यों नृदुरङ्गविग्रहः प्रत्यादेवैः कवैः अभियाचितः तस्मै नमस्ते अविदते हिदायधीति हरिवशे चापि भगवन् नरहरिरूपेण अस्ते तत्र उपग्रहण निमित्तमुत्तरात्रापि दास्ये तद्दयितं रूपं महापुरुषगुणवाचिनो महाभागवत इत्यताणव कुलतीर्थीकरण शीलाचरित प्रह्लादो अव्यवधान अनन्य भक्ति योगेन सह तत्वर्ष पुरुष रूपास्ते इदं चोदाहरति ओं नमो भगवते नरसिंहाय नमस्तेजस्तेजसे आविर्भव वज्रनग वज्रदंष्ट हर्माशयान्यरन्तय तमो ग्रस ओं स्वाहा अभयम् आत्मनि वो इष्ट ओं श्रौं स्वस्त्यस्त विश्वस्य कालप्रसिद्धतां ध्यायन्तु बोधाने शिवं विदोदय मनस्य भद्रं भजता तदोक्षजे आवेशतं न मदिरप्यहैदुकी महारदारात्मजवित्त बन्धुषो संगो यदि स्यात् भगवत्प्रियेष्णः य प्राणवृत्त्या परिदुष्ट आत्मवान् सिद्ध्यदूरान्न तदेन्द्रिय प्रियः यत्सङ्गलप्तं निजविद्य वैभवं तीर्थं महो संस्पृशतां हि मानसं हरत्यजो अन्धः श्रुतिभिर्गतो अङ्गजम कोपैन सेवेद मुकुन्द विक्रमं यस्यास्ते भक्ति भगवत्यकिञ्चन सर्वैर्गुणैस्तत्र समासदे सुरः हरभक्तस्य कुतो महद्गुण मनोरथेना सति दावदो बहिः हरिः साक्षात् भगवान् शरीरिणमः हरिः साक्षात् भगवान् शरीरिणम् आत्मा चषाणामिव द्वयमीप्सितं हित्वामहंस्तम यदि सञ्चते गृहे तदा महत्त्वं वयसा दम्पती नाम तस्मात् रजो राग विषाद मन्यो मानस्पृह भय दैन्यादि मूलम हित्वा गृहं संसदि चक्रवालम दसिंहपादं भजता हुदोपयमिति खेदमाल्यापि भगवान् कामदेव स्वरूपेण लक्ष्म्यः प्रियचिकीर्षया प्रजा वदे दुःखितॄणां पुत्राणां तत्वर्षपदिनां पुरुषायुषा अहोरात्रं परिसङ्ख्यानां या संकर्भः महापुरुषं महास्त्र तेजसोत्तेजित मनसां विध्वस्ताभ्यसवः सर्व संवत्सरान्ते विनिपतन्ति आदिवसुललित गतिविलास विलसित रुचिरहासलेस अवलोक लीलयः किञ्चित् उत्कम्पितं सुन्दरभ्रूमण्डलं सबः वदनारविन्दश्रया रमं रमयन् इन्द्रियाणि रमयते तद्भगवतो मायामयं रूपं फलं समाधियोगेन रमादेवी संवत्सरस्य रात्रिषु प्रजापदे दुहितृभिरुपदेवेदाहत्सु च तद्भद्रभिरुपास्ते इदं चोदाहरति ओं हरां हरिं हुरुं ओं नमो भगवते ऋषिकेशाय सर्वगुण विशेषेण विलक्षितात्मने आहोदिनां चित्तिनां चेतसां विशेषाणां चाधिपतये षोडश खलायश्चन्दोमयाय अन्नमयाय अमृतमयाय सर्वमयाय सहसे ओजसे बलाय कान्ताय कामाय नमस्ते उभयत्र भूयात् श्रिय प्रतिष्ठा ऋषिकेश्वरं स्वतः ह्यारात्यलोके पदिम आशासदे अन्यम तासां नदे वै परिभान्त्यपत्यम प्रियम धनायुंषि यदो अस्वतन्त्रः सवै पदिः स्यात् अहुदोपय स्वयं समन्तदपादि वयादुरं जलम स एवेदरदापिदो वयम नैवात्मलापादपि मञ्जते परम यादस्य देपाद सरोरुहात्खनम निकामयेत्याखिल कामलम्पडा निकामयेत् साखिल कामलम्पडा तदेव रासिप्सितम् ईप्सितो अर्चितो यद्भक्नयाञ्च्या भगवन् प्रतप्यते मत्प्राप्तये अजयसं सुरासुरादयस्तप्यन्त वक्रं तप ऐन्द्रियेतीयः यदि भवत्पादपरायणान् मां विन्दन्त्यहं त्वत्कृतया यदो अजित स त्वमप्यच्युतं शेष्णीवन्तितं खरां भुजं यत्तथायि सात्वतां बिभर्षिमां लक्ष्मवरेण्यमायः क ईश्वरस्येहितुं मोहितुं विभुर्यते रम्यकेच्च भगवतः प्रियतमं मात्स्यम् अवताररूपं तत्वर्षपुरुषस्य मनोः प्राक् प्रदर्शितं स इदानीम् अपि
महदा भक्ति योगेन आराधयदीदं चोदहरति। ओम नमः भगवते मुख्यधमाय नमः सत्वाय प्राणाय ओजसे सहसे बलाय महामत्स्याय नमः इति। अंतर्बहिश्चाखिल लोकपालकिरतुष्टरूप वज्रस्वरुस्पनः स ईश्वरस्तमयैतम वसे अणयन्नाम्ना यदा दारमयं नरस्त्रियं यं लोकपालकिलः मत्सरद्वरा हित्वा यदन्तो अभि पदक् समेत्य च पादुं न शेखरन्ति वदश्चतुष्पथः सरिषभमस्ताणु यदत्र दृश्यते भवान् युगान्तार्णव ऊर्मिमालिनी श्रोणिम् इमां मोषधि विरुतां निधिं मया सहोरु क्रमदे अजभोजसा तस्मै जगत्प्राणघनात्मने नमः इति। हिरण्मये अभि भगवान् निवसति कूर्मतलं विप्राणस्तस्य तत्प्रियतमम् तनुमध्यमा सह वर्षपुरुषैः पितृगण अधिपतिरुपदापति मंत्रमिमां चाणुचपति। ओम नमो भगवते अगुपाराय सर्वसत्त्वगुणविशेषणाय अनुपलक्षित स्थानाय नमो पष्पणे नमो पुण्य नमो नमो अवस्थानाय नमस्ते। यत्र पुमेतन निजमाय अर्पितम् आत्मस्वरूपं बहुरूपरूपितम् संख्यान यस्यास्त्य यदोपलम्पणात् तस्मै नमस्ते अभ्य पदे स्वरूपिणे जरायुजं स्वेदजम् अण्डजोत्पितं चराचरम् देवर्षि पितृभूतमैत्रियं चौखं खिष्यतिः शैलसरित् समुद्र ग्रहक्षेत्याभिधेय एकः यस्मिन् असंख्येयं विशेषनाम रूपाकृतव कविभिः कल्पितेयम्। संख्याया तत्त्वदृशा वणीयते तस्मै नमः सांख्य निदर्शनाय दे इति। उत्तरश्च पुरुषः भगवान् यज्ञपुरुष कृत वराहरूप आस्ते तं तु देवी हैषा भूः सह गुरुभिर् अस्खलितं भक्तियोगेन उपदापति इमां च परमाम् उपनिषदम् आवर्तयति ओम नमो भगवते मंत्रतत्वलिंगाय यज्ञकृतवे महा आत्मरावयवाय महापुरुषाय नमः कर्म शुक्लाय त्रियुगाय नमस्ते। यस्य स्वरूपं कवयोः विवक्षितो वनेषु आरुष्यक जातिवेद सम्मत्तन्ति मत्ता मनसा तिदृक्षवः गौडम क्रियाते नम ईरितात्मने द्रव्यक्रिया हेत्वयने शकर्तृभिर् माया गुणेर वस्तु निरीक्षितात्मने अन्वेक्षयांगादिशयात्म बुद्धिभिर् निरस्त माया कृतिके नमो नमः करोति विश्वस्थिति संयमोदयं यस्यप्सितम् अन्यप्सितम् ईक्षितुर्गुणैः माया यदायो ब्रह्मदे तथा स्वयं रामनो नमस्ते गुणकर्म साक्षिणे प्रमद्य दैत्य प्रतिपारणं पदे यो माम रसाय जगदादिसोकरः कृत्वा कृतं श्रे नरकात् उदन्पदः निपेप प्रणतास्मितं विपुमिति। श्री हरे नमः श्री नमः गोपिका जीवनस्मरण गोविंद गोविंद अदय गुण विंशत्यः। श्रीशुगोवाच किं वर्षे वर्षे भगवन्तम् आदिपुरुषं लक्ष्मणाकृजं सीताभिरामं रामं तच्चरण सन्निकर्षापि रतः परमबाहपदो हनुमान् सह किं पुरुषैर् अविरत भक्तिरूपास्ते आशिषेण सह गन्धर्वैर् अनुगीयमाणां परमकल्याणिं भद्र भगवत्कथां तं सम् उपशृणोति स्वयं चेदं गायति। ओम नमो भगवते उत्तम श्लोकाय नमः आर्यलक्षणशील व्रताय नमः उपशिक्षितात्मने उपासित लोकाय नमः साधुवाद निकषणाय नमः ब्रह्मण्य देवाय महापुरुषाय महाराजाय नमः इति। ब्रह्मण्य देवाय महापुरुषाय महाराजाय नमः इति। ब्रह्मण्य देवाय महापुरुषाय महाराजाय नमः इति। यत्तत् शुद्ध अनुभवं मात्रमेकं स्वदेश सत्वस्तु गुण व्यवस्थम प्रत्येक प्रशांतम सदयोपलंपनम क्षणामरूपम निरहं प्रपत्ये मत्यावतारस्तिह मत्य शिक्षणम रक्षोवदायैव न केवलं विभो कुतोऽन्यथा स्यात् रमतस्प आत्मनः सीताकृतानि व्यसनान्यस्वरस्य न वै स आत्मपदम सौरतमः सक्तस्त्रिलोक्यम भगवान् वासुदेवः न श्रीकृतं कस्मान्मश्नुविद न लक्ष्मणमुच्चापि विहातुमर्हति। न जन्मनो न महदो न सौभगम न वाङ् न पुत्तिर्न आकृतिस्तोष हेतुः तैर्यतैव सृष्टानपि नो मनोगसश्चहार संख्येपद लक्ष्मणाकृजः असुरो असुरः पाप्यत बाणुतो नरः सर्वात्मनज्ञ सुकृतज्ञमुत्तमम् भजेत रामं मर्जाकृतिं हरिं ह्यवुत्तराणन् यत् कौसलान्तिपमिति। भारते अभिवर्षे बहवन् नारायणाख्य आकल्पान्तम् उपस्थितं धर्मज्ञान वैराग्य ऐश्वर्योपशमो परमात्मोपलम्बनम् अनुग्रहाय आत्मपदाम् अनुकम्पया तव अव्यक्त गतिश्चरति। तं भगवान् नारदो
वर्णाश्रमावधिभिर् भारतभिः प्रजाभिर्भगवत् प्रोक्तोप्यम सांख्य योगाप्यम भगवत् अनुभावोपवर्णनम सावर्णिर् परम भक्ति भावेन उपसरति इदम चापि गृह्णाति। ओम नमो भगवते उपसमशीलाय उपरदात्म्याय नमो अहिंसन वित्ताय ऋषिऋषभाय नर नारायणाय परमहंस परम पुरुगुरुवे आत्मरामाधिपतये नमो नमः इति गायति चेतम हर्तास्य सर्गादृशयो न पत्यते न हन्यते देहगतोऽपि दैहिकैः दृष्टनदृक्यस्य गुणैर्विविधुच्यते तस्मै नमः असक्त विविक्त साक्षिणे इदं हि योगेश्वर योगनैपुणम हिरण्यकल्पो भगवन् जगादयत् यदन्तकाले त्वयि निर्गुणे मलहो भक्तिः तदिदोज्जित दुष्कलेबरः यद ऐहिकामुष्मिक कामलम्बडः सुदेशदारुष धनुष चिन्तयन् संगेद विद्वान् भूगले वरात्ययात् यस्तस्य यत्नः श्रम एव केवलम् तन्न प्रभुत्वं खुगले वरार्पितां तन्मायि अहं ममताम् अदोक्षज विन्त्याम बेरासुभयं सुदुर्भितां विदेहि योगम त्वयिन स्वभावमिति। भारते अप्यस्मिन् वर्षे सरिचैलः सन्ति बहवो मलयो मंगलप्रस्थो मैनागस्त्रीकूड ऋषभः कूडक कोल्लः सत्यो देवगिरि ऋषभ ऋष्यमुख श्रीशैलो वेङ्कट महेन्द्रो वारितारो नितिन्त्यः सुक्तिमान् वृक्षगिरिः द्रोणचित्रगूडो गोवर्धन रैपतः खगुपो नीलो गोघामुख इन्द्रकीलः कामगिरिरिति चान्यच्च शतसहस्रशः शैलास्तेषां निदम्ब प्रभव अदालत्यश्च सन्त्या संख्यातः एतासाम् अभो भारत्यः प्रजानामपि त्येव पुनन्तीनाम् आत्मना च उपस्पृशन्ति। चंद्रवसा ताम्रवर्णे अवडोदा कृतमाल वैहायसी कावेरी वेणी पयस्विनी सर्गरावत्ता तुंगभद्रा कृष्णा पेन्या भीमरदी गोदावरी निर्विन्त्या पयोष्णी तापी रेवा सरसा नर्मदा चर्मन्वदी सिन्धुरन्तः शोणश्च नदो महानदी वेदस्पति ऋषिकुल्य त्रिसामा कौशिकी मंदाकिनी यमुना सरस्वती त्रिशत्वती गोमती सरयू रोदस्पति सप्तपदी सुषोम सदत्रु चंद्रभाग मरुत्वता वेदस्ता शक्ति वस्पि विश्वेदि महानत्यः चंद्रवसा ताम्रवर्णी अवडोदा कृतमाला वैहायसी कावेरी वेणी पयस्विनी सर्गरावर्ता तुंगभद्रा कृष्णा वेण्या भीमरदी गोदावरी निर्विन्त्या पयोष्णी तापी रेवा सरसा नर्मदा चर्मन्वती सिन्धुरन्तः शोणश्च नदो महानदी वेदस्पति ऋषिकुल्य त्रिसामा कौशिकी मंदाकिनी यमुना सरस्वती त्रिशत्वती गोमती सरयू रोदस्वती सप्तपदी सुषोमा सदत्रु चंद्रभागा मरुत्वता वितस्ता असिग्नि विश्वेदि महानत्यः अस्मिन्नेव वर्षे पुरुषैर्लब्धजन्मभिः शुक्ललोहित कृष्णवर्णेन स्वारब्धेन कर्मणः दिव्यमानुष नारकगतयो बह्य आत्मना आनुपूर्वेण सर्वह्येव सर्वेषां विधीयन्ते यदा वर्ण विधानम् अववर्गश्चापि भवति यो असौ भगवतिः सर्वभूतात्मन्यात्म्ये अनिरुक्तेः अनिलयनेः परमात्मनेः वासुदेव अनन्य निमित्तं भक्तियोग लक्षणो नानागति निमित्त अविद्या ग्रन्थि रन्तनत्वारेण यदा हि महापुरुष प्रसंगः एतते हि देवा गायन्ति अहो अमिषम किम् आहारि सोपणम प्रसन्न येषम स्वित्वद स्वयं हरिः ये जन्म चरदत्तम वृषभारदाचर्य मुखन्त सेवा उपैकम स्पृहाहीनः किं दुष्करेण कृतिभिस्तव व्रतैः दानादिभिर्बह त्युजयेन फल्गुना न यत्र नारायण पादपङ्कजस्पतिः प्रमुष्टादिसयेन्द्रियोत्सवात् अल्पायुषं स्थानजयात् पुनर्पपात् शनायुषं भारतभोजयो वरम्। षडेन मत्येन कृतं मनस्विनः संयस्य संयन्त्यभयं पदं हरेः न यत्र वैकुण्ठ कदा सुधा बह न सातव बाहवदस्तदाश्रयः न यत्र यज्ञ समः महोत्सवः सुरेशलोहाभि न वै सेव्यदाम प्राप्तां दुर्जातिमे गृहे च जन्तवहो जानकर्याद्रव्य कलाभ सम्प्रदाम न वै यदेरन्न पुनर्भवा यब्दे भूयः वणोका इव यान्ति बन्तनम ये सत्यया बर्हिशिभागोसो हविर्निरुक्तमिष्टिम विधिमन्त्रवस्तुतः यः पृथङ्नामभिराहुतो मुदा कृष्णादिपूर्णः स्वयं आशिषाम प्रभुः सत्यं सत्यात्तिदमत्तिदो नृणाम नैवार्थदो यत् पुनरत्तिदादयतः स्वयं विदत्ते भजतम् अनिच्छतम् इच्छाभिधानं निजपादपल्लवम् यद्यत्र नः स्वर्गसुखावशेषितम् स्पष्टस्य सूक्तस्य कृतस्य शोभनम् तेनाचनापि स्मृतिमज्जन्म न स्यात् वर्षे हरिभजतां संतनोति। शिशुवाच जम्बुद्वीपस्य च जम्बुद्वीपस्य च राजन् उपद्वीपान् ये हैग उपदिशन्ति सगरात्मजैश्चान्वेषण अस्व अन्वेषण इमां महिम परिधो निघनद्भिर्
उपकल्पितान्य तथ्यता स्वर्ण प्रस्थ शुक्ल आवर्तन रमणको मंत्र हरिण पांचजन्य सिंहलो लंकेदि एवं भारतोत्तम जम्बुद्वीप वर्ष विभागो यदुपदे यदोपदेशम उपवर्णित इति श्री हरि नमः शम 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 गोपिका जीवनस्मरण गोविंद गोविंद अद विंशत्यः श्री सुगवाच अद परम प्रक्षादीनां प्रमाण लक्षण संस्थानतः वर्ष विभाग उपवर्णिते जम्बुद्वीप अयम यावत् प्रमाण विस्तारस्तावद शारो ततिना परिवेष्टितः यतः मेर जम्बाक्येन लवणोदधि रवि तदो ते गुण विशालेन प्लक्षाख्येन परिक्षिप्त यथा परिघ वाक्योपवनेन प्लक्षो जम्बो प्रपाणो ते वाक्याघरो हिरण्मय उपस्थितः यत्राग्निरुपास्ते शब्दजिह्वस्तस्याधिपतिः प्रियव्रतात्मज यत्मजिह्वः ते स्वं तेवं शब्दवर्षाणि विभज्यः शब्दवर्षनामप्य आत्मजप्य साहलय्य स्वयं आत्मयोगेनोपरराम शिवं यवसं सुभद्रम शान्तं क्षेम अमृतम् अभयम् इति वर्षाणि देशो गिरयो नत्यश्च सदैव अभिज्ञातः मणिघोड़ वज्रघोड़ इंद्रशैलः ज्योतिष्मान् सुपर्णः हिरण्यष्टीवो मेघमाल इति सेतुशैलः वरुणः नृम्ना आङ्गिरसि सावित्रे सुप्रभातं परा सत्यं बल इति महारथ्यः यासम जलोपस्पर्शनं विद्युद्रजस्तमसो हंस पतङ्गोत्पायन सत्याङ्ग संज्ञाश्चत्वारो वर्णः सहस्रायुषो विबुधोपसन्दर्शनं प्रजनन स्वर्गद्वारं तज्ञः विद्यया भगवन्तं ऋषिमयं सजमात्मानं भजन्ते प्रत्नस्य विष्णुरूपम् यत् सत्यस्य तस्य ब्रह्मणः अमृतस्य मृत्युश्च सूर्यमात्मानममि सूर्यम् आत्मानमिमहीति लक्षादश पंचसु पुरुषाणाम् आयुरिन्द्रियम् ओजः सह बलम बुद्धिर्विक्रमः इति च सर्वेषाम् औत्पत्तिः सिद्धिरविशेषेण वर्तते लक्ष समानेन उक्षुरसोदेन आवर्तो यदा ततः ते भवाभिः साल्मलो ते गुणविशालः समानेन सूर्येदेन आवृतः परिवृङ्क्ते यत्र वै शाल्मली प्रक्षायाम यस्य भावकिलः निलयमाहुर भगवदश्चन्दस्तुतः पदत्रिराजस्य सा ते बहोदये उपलक्ष्यते तत्त्वेवाधिपतिः प्रियव्रतात्मजो व्यक्तबाह स्वसुतेभ्य शब्दभ्यस्तन्नामानि शब्दवर्षाणि व्यभजत् सुरोचनम सौमनस्य रमणकम देवदर्शम पारिपत्रमाह आप्यायनम् अभिज्ञातविधि देशवर्षात्रयो नत्यश्च शब्दैव अभिज्ञातः स्पर्शः सतशृङ्गो वामदेव कुन्तो मुकुन्तः पुष्पवर्ष सहस्रशतिरिति अनुमति सिनी वाली सरस्वती कुहु रजनी अनंत राखेदी तत्वर्ष पुरुष सुधर वीर्यतर वसुंतरे संतर संज्ञा भगवंतं वेदमयम सोम आत्मानं वेदेन यचन्ते स्वगोभिः पितृदेवेभ्य विभजन्य कृष्ण शुक्लयोः प्रजानां सर्वासाम राजान्त सोमन अस्तिति एवं सुरतत् बहिस्तत् त्रिगुण समानेन आवृतः कृतोदेन यथा पूर्वं कुशत्वे यस्मिन् कुशस्तम्भो देवकृतस्य तत्तेवाख्याखरो ज्वरण इवापरः स्वसर्परोषिषा दिशो विराजयति तद्वैव पतिः प्रयव्रतः राजन् हिरण्यहृदः नामः स्वं तेवं शब्दभ्यः स्वपुत्रेभ्यः यथा भागं विभज्य स्वयमदवादिष्टद वसुवसुदान दृढरुचिरानाभिगुप्तस्तुत्य वदविविक्त वामदेव नामप्यः देशवर्षेषु सीमागिरियो नत्यश्चाभिज्ञातः शब्दैव चतुःशृङ्गः कपिल चित्रकूटो देवानीक उत्परोमा द्रविण इति रसगुल्य मधुगुल्य मित्रविन्ता सुतविन्ता देवकर्पा कृतच्युता मंत्रमालेति यासां पयोभिः कुशत्येव कुशः कुशलकोपिता अभियुक्त कुलक संज्ञा भगवन्तं जातवेद स्वरूपिणं कर्मकौशलेन यचन्ते परस्य ब्रह्मणः साक्षाज्जातवेदः सिहि अब्जपात् देवानां पुरुषाङ्काणां यज्ञेन पुरुषं यचेति तथा कृतोदात्त बहिः क्रौञ्चत्येव द्विगुणः स्वमानिनः शिरोदेन परितः उपक्लुप्तः विदो यदा कुशत्येव कृतोदेन यस्मिन् क्रौञ्चो नाम पर्वतराजो त्रिवणामनिवर्तक आस्ते यो असौ गुह प्रहरणोन्मदित नितंब कुंचाभिः शिरोदेन आसिज्यमानो भगवदवर्णेन अभिगुप्तो विभयो बभूव तस्मिन्नवे प्रयव्रतो कृतपृष्ठो नामाधिपतिः स्वे द्विवे वर्षाणि शब्द विभज्य तेषु पुत्रनामसु शब्दरिक्तान् वर्षपान् निर्वेश्य स्वयं भगवान् भगवतः परमकल्याणयशसः आत्मबोधस्य हरे चरणरविन्दम् उपजगाम
आम मधुर्हो मेघपृष्ठः सुदामः प्राजुष्टो लोहितार्नो वनस्पतिरिति कृतपृष्ठ सुतास्तेषामवर्षगिरियः सप्त सप्तैव नत्यश्चाभिख्यातः शुक्लः वर्तमानो भोजन बर्हिनो नन्तो नन्तरः सर्पदोपत्र इति अभय अमृतौघा आज्यका तीर्थपति वृत्तिरूपवती पवित्रपति शुक्लेदि यासमपः पवित्रमलम उपयुञ्चाणः पुरुषो ऋषभद्रविण देवसंज्ञा वर्षपुरुष आमो अवोमयम् देवमवाम पूर्णेनाञ्चलिन यजन्ते आवह पुरुषवीर्यास्त पणन्तिर्भुर्भुवस्सुवः दानः पणितां येवग्नि स्पृशतामात्मना भुवैति। एवं फलस्तात् शिरोदात् परिद उपवेशित साहते भवत्वात्रिंशल्लक्षयोजनायाम समानेन चह ततिमण्डोतेन परितः यस्मिन् शाखो नाम महीरुहः स्वक्षेत्रव्यपदेशको यस्यः महासर्विकन्दस्तमत्येवम् अनुपासयति तस्यापि प्रयवर्तयेवादिपतिर्नाम्नः मेधातिथिः स्वाभिः विभज्य शब्दः वर्षाणि मुद्रनामानि देशोः स्वात्मजान् पुरो जपमणो जप अपमान धूम्रानेघ चित्रदेव बहुरूप विस्पदार संज्ञानिताप्य अधिपतिन् स्वयं भगवत्यनन्तः वेशितं मदिस्तपोवनं रविवेश एदशवर्षमर्यादागिर्यः नत्यश्च शब्दैव हि शरणं गुरुशृङ्गौ बलवत्र सदगेसर सहस्रश्रोतो देवपालो महानसैतिः अनग आयुद्धः उभयस्पष्टिर अपराजिता पञ्चपतिः सहस्रश्रुति निजित्ततिरिति तत्वर्षपुरुष ऋतुव्रत सत्यव्रत दानव्रत अणुव्रत नामाणः भगवन्तं वायुपात्मकं प्राणायाम विद्युत रजस्तमस परम समाधिना यचन्ते अन्धप्रवेश्य बोधानियोपिपत्यात्मकेतुभिः अन्तर्यामेश्वरः साक्षात्पादुनो यत्वशे स्फुटम् एवमेव ततिमण्डोदात् परतः पुष्करत्येवस्तवदो ते गुणायाम समन्ततोपकल्पितः समानेन स्वादुदकेन समुद्रेण बहिरावृतो यस्मिन् बृहत्पुष्करम् जरणशिखा अमलकम् बृहत् पुष्करं जरणशिखामलग नखपत्रायुधायुधं भगवद कमलासनस्य अध्यासनं परिकल्पितं तद्देव मध्ये मानसोत्तरनामैक येवार्वाचीनं पलाचीन वर्षयोर् मर्यादा चलो आयुधयोजनोत्सायायामो यत्तद् सदस्रसु दक्षसत्पर्हि पुराणिः लोकपालानाम् इन्द्रादीनां यत्तुपरिष्टात् सूर्यरथस्य मेरुम परिभ्रमदः संवत्सरात्मकं चक्रं देवानाम् अहोरात्राभ्यां परिभ्रमति तद्देवस्य अधिपतिः परिव्रतः वेदिहोत्र नामैतस्य आत्मजौ रमणगतादिकिनामाणव वर्षपति नियुज्य स्वयं पूर्वजवत् भगवत् कर्मशील ये वास्ते तत्वर्षपुरुष भगवन्तं ब्रह्मरूपिणं सकर्मकेन कर्मणा आराधयन्ति तमचोदहरन्ति यत्तत्कर्ममयं लिङ्गं ब्रह्मलिङ्गं जनो अर्चयत् यहान्तमद्वयं शान्तं तस्मै भगवते नमः इति ऋषिर्वाच ततः परस्तल्लोकालोकानामाचलो लोकालोकयोरन्तराले परितवोपक्षिप्तः यावन्मानसोत्तरे मेरोरन्तरं तावती भूमिः काञ्चन्यान्याम् आदर्शतलोपमा यस्यां प्रहितः पतत्वनः कथञ्चित् पुनः प्रत्युपलभ्यते तस्मात् सर्वसत्त्वं परिहृतासीत् लोकालोक इति समाख्यः यदनेन अचलेन लोकालोकस्य अन्तर्वर्तिनावस्थाप्यते स लोकत्रयान्ते परितः स्मरणे विहितः यस्मात् सूर्यादीनां ध्रुव अभोर्गाणां ज्योतिर्गणानां कवस्तयो अर्वाचीनां स्त्रीन् लोकान् नाविदन् बाणा न कदाचित् पराचीन भवितुम् उत्सहन्ते तावदुन्नाहनायामः एतावन् लोकविन्यासो मानलक्षण संस्थाभिर्विचिन्तितः कविभिः सदुः 50 कोटिगणितस्य भूगोलस्य तुरीयभागो अयं लोकालोकाचलः तत्पृष्ठत् सदस्वासास्मात् आत्मयोनिन अखिल जगत् गुरुणा अधिनिवेशित यो ये तीर्थपतये वृषभः पुष्करचूडः वामनः अपराजित इति सहलोकस्थितिहेतवः तेषां स्वविभूतिनाम लोकपालनं च विविध विद्योपब्रह्मणाय भगवान् परम महापुरुषो महाविभूतिपतिर्
अंतर्याम्यात्मनो विशुद्ध सत्वम धर्मम ज्ञान वैराग्य ऐश्वर्य अष्टमहासिद्ध्योपलक्षणम वैश्वक सेनादिभिः स्वपार्षद प्रवरहे परिवारितो निज वरायुधो स्वपितरे निज भुजदण्डैः संतारयमाणस्तस्मिन् गिरिवरे समन्तत सकललोकस्वस्तय आस्ते आकल्पमेवं वैषम गद एष भगवन् आत्मयोः मायया विरचित विविध लोक यात्रो गोविदा इत्यर्थः यो अंदर विस्तार एदेन षडोग परिमाणमच्च व्याख्यातम यत् बहिर्लोक आलोकाचरत् ततः परस्तात् योगेश्वरगतिं विशुद्धाम् उदाहरन्ति अंडमत्यकतः सूर्योत्याप भूम्योर यतन्तरम् सूर्य अंडगोळयोर्मध्ये कोट्यस्योः पंचविंशतिः मृदे अंड एव एतस्मिन् यत्ततो मार्तण्ड यदि व्यपदेशः हिरण्यगर्भ इति यत् हिरण्याण्डम समुद्भवः सूर्यनिः विपज्यन्ते दशकं चौर्महि विदा स्वर्गापवर्गव नरकः असोगांसिच्च सर्वसः दैवदृज्य मनुष्याणां सविरुदाम सर्वजीवनिकायानां सूर्य आत्मा दृगेश्वरः श्री हरे नमः शरण गोपिका चरण स्मरण गोविंद गोविंद अदे गोविंद सत्यः श्री सुवाच एतावनेव भूपडयस्य सन्निवेशः प्रमाणलक्षणतो व्याख्यातः एतेन हि दिवः मण्डलमाणं तत्विदः उपदिशन्ति यथा तितलयोर्निष्पापादीनां दे अन्तरेणान्तरिक्षं तत्त्वयं सन्तितं यन्मत्यगतो भगवंस्त दबदां तपन आदपेन त्रैलोक्यमें प्रदपत्य पपासयत्यात्मवास स एषः उदकयन दक्षिणायन वैशुवद संज्ञाभिर्मान्त्य शैत्र्य समानाभिर्गतिभिः आरोहण अवरोहण समान स्थानेषु यदा सवणम् अभिपत्यमानदिषु राशिषु अहोरात्राणि ते ह्रस्व समानानि विदत्ते यदा मेषतुलयोर्वर्तते तदा अहोरात्राणि समानानि भवन्ति यतः वृषभादिषु पंचसु च राशिषु चरति तदा हान्येव वर्तन्ते हर्षति च मास्यैः घटिका रात्रिषु यदा वृश्चिकादिषु पंचसु वर्तते तदा अहोरात्राणि विपर्ययानि भवन्ति यावत् दक्षिणायनमहानि वर्तन्ते यावत् उदकयनम् रात्रयः यावत् उदकयनं रात्रयः एव नवकोट्यम् पंचाशल्लक्षाणि योजनानां मानसोत्तरं गिरिपरिवर्तनस्यो उपदिशन्ति तस्मिन् इन्द्रियपुरीं पूर्वस्मान् मेरुर् देवदानीं नाम दक्षिणादो याम्याम संयमनीं नाम पश्चात् वारुणीं निम्लोचनीं नाम उत्तरतः सौम्याम विभापरीं नाम दासोदयमत्याह्नास्तमय निषीदानीति बोधनम प्रवृत्ति निवृत्ति निमित्तानि समय विशेषेण मेरु चतुर्दशम तत्रत्याणाम दिवसमत्यङ्गत ये सदा आदित्यस्तपति सव्येनाचलं दक्षिणेन करोति यत्रोदेति तस्यः समानसूत्रनिपाते निम्लोचति तत्र क्वचनः स्यन्तेन अविदापति तस्य हैष समानसूत्रनिपातेः प्रस्वापयति तत्र कथं न पश्यन्ति एतं समणुपश्यरन् यदा चैन्द्रियः पूज्यः प्रचलते पंचदश खडिगाभिर्याम्याम सपादुकोटित्वयम् वचनानां सातत्वादर्शलक्षणानि साधिकानि चोपयादि एवं ततो वारणीं सौम्याम् ऐन्द्रिंशः पुनस्तदन्ये च ग्रह सोमादयो नक्षत्रे सहज्योतिश्चक्रे समुपचित्यन्ति सखपा निम्लोचन्ति एवं मुहूर्तेन 34 लक्ष योजनानि 800 सौर अधस्त्रयीमयो असौ चतुर्षु परिवर्तते पुरुषु यस्यैकं चक्रं द्वादशारम षण्णेभिः त्रीणापि संवत्सरात्मकं समामनन्ति तस्याक्षो मेरुर्मुत्तरः कृतः मानसोत्तरः कृते भागो यत्र प्रोदम रविरथचक्रम तैलयन्त्रचक्रवत् भ्रमण मानसोत्तरगिरौ परिभ्रमति तस्मिन् अक्षये कृतमूलः द्वितीयः अक्षस्य दुर्यमानेन सस्मिदस्तैलयन्त्राक्षवत् ध्रुवे हृदो परिभागः अधनिरस्तौ 70 लक्ष योजना
तद्दुरीयं भागविशालस्तावान् रतिरथयुगो यत्र हयश्चन्दो नामाणः शब्दारुणयोजिता वहन्ति देवमादित्यं परस्तत्तु सविदुररुणः पंच पश्चाश्च वियुक्तः सौत्ये कर्मणि खिलास्ते तदा बालहिल्यां ऋषिः अंगुष्ठपर्पमात्र षष्टिसहस्राणि परतसर्व्यः सूक्तवाहाय नियुक्तः संस्तुवन्ति तदान्यच्च ऋषिः गन्धर्वाप्सरसो नाह ग्रामण्यो याददान देवः इत्यैकैकसो गणः शब्दसददशमासि मासि भगवन्तं सूर्यमात्मानं नानानामानं पृथक् नानानामानः पृथक् कर्मभिर्द्वन्द्वश उपासते लक्षोत्तरं सात नवकोटि योजनं परिमण्डलं भो पडयस्य क्षणेन सगव्युत्युत्तरं द्विसहस्र योजनानि स भुङ्क्ते श्री हरे नमः शरणं शरणं गोविंद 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 अदत्वाविंशत्यः अदत्वाविंशत्यः राजवाच यदि तत् भगवद आदित्यस्य मेरं द्रवं च प्रदक्षिणेन परिक्रामदो राशि नाम अभिमुखं प्रचलितं च प्रतिक्षणं भगवतो उपवर्णितम् अमुष्य वयं खादम् अणुमिमहीति सहोवाच यदा खोलाचक्रेण प्रमदं तथा शक्यानां पिपीलिकादीनां अधिरन्यैव प्रदेशान्तरेषु अप्युपलभ्यमानत्वादेवं नक्षत्रराशिभिरुपलक्ष्यतेन कालचक्रेण ध्रुवं वेलं च प्रदक्षिणेन परितापता सह परितापमानानां तथा शयानां सौजातीनां ग्रहाणां अधिरन्यैव नक्षत्रान्तरे राश्यन्तरे चोपलभ्यमानत्वात् स एष भगवान् आदिपुरुष एव साक्षात् नारायणो लोकानां स्वस्तया आत्मानं त्रयीमयं कर्म विशुद्धिनिमित्तं कविभिरपि च वेदन विजिज्ञास्यमानो द्वादशदा पिपच्च षत्सु वसन्तादिषु ऋतुषु यदोपजोषं ऋतुर्गुणान् यदतादि तमेदमिह पुरुषास्त्रया विद्यया वर्णाश्रमाचारानुपदा वच्चावचहि कर्मभिराम्नादैर्योगविधानश्च श्रद्धयः यजन्तो अचिञ्चसा श्रेयः समधिगच्छन्ति आदश येष आत्मः लोहानामत्याव पृथिव्यरन्तरेण नववलयस्यं कालचक्रगतो द्वादशमासन पुङ्क्ते राशि संख्यान् संवत्सर अवयवान् मास पक्षद्वयं दिवा रक्तं चेदि सपादर्क्षद्वयम् उपदिशन्ति यावदः षष्ठमं सम्पुञ्चेत सवे ऋतुरित्युपदिश्यते संवत्सर अवयवः पादचः यावदार्तेन नववीत्यं प्रचरति तं कालमयनम् आचक्षते आदच यावन्नवमण्डलं सह याव पृथिव्यर्मण्डलाभ्यां हास्येन सह विपुञ्चेत तं कालं संवत्सरं परिवत्सरम् इडावत्सरम् अणुवत्सरम् वत्सरमिति वाणर्मान्त्य सैत्रियं समगतिभिः समामणन्ति एवं चन्द्रमा अर्ककवस्तिप्य उपरिष्ट लक्षयोजनद उपलभ्यमान अर्कस्य संवत्सरभुक्तिं पक्षाभ्यं मासभुक्तिं सपादक्षाभ्यां दिनेनैव पक्षभुक्तिम् अक्रचरि कृतदरगमनो भुङ्क्ते आदचाभुज्यमाणाभिश्च कलभिरमराणां क्षीयमाणाभिश्च कलाभिः पितॄणाम् अहोरात्राणि पूर्वपक्षा परपक्षाभ्यां वितन्पाणः सर्वजीवनिवः प्राणो जीवश्चैकमेकं नक्षत्रं त्रिंशदा मुहूर्तिर्भुङ्क्ते येष षोडशकलः पुरुषः भगवन् मनोमयो अन्नमयो अमृतमयो देवपितृ मनुष्य भूत पशु पक्षी सरीसृपविरुतां प्राणाप्यायन शीलत्वात् सर्वमय इति वर्णयन्ति तदो भ्रष्टात् त्रिलक्षयोजनतो नक्षत्राणि मेरुम दक्षिणेनैव कालायन ईश्वरयोजितानि सहाभिजिता अष्टाविंशति तदो भ्रष्टात्तोषणां त्रिलक्षयोजनत उपलभ्यते त्वरतः पश्चात् सहैव अमार्कस्य शैत्यमान्त्य साम्य अविर्गतिभिरार्कवच्चरति लोकानां नित्यदा अनुकूल एव प्रायेण वर्षयंश्चारेण अणिमीयते स वृष्टिविष्टम्ब ग्रहोपशमनः वसनसा बुधः व्याख्यादस्तत उपरिष्टात् त्रिलक्षयोजनतः बुधः सोमसुद उपलभ्यमानः प्रायः शुभ
कृत्यदा कृत्यदार्कात् व्यतिरिच्यतः तथा तथा विधाता तदादिवादा प्रायणः वृष्ट्यादि भयम् आशंसते आदवर्त्वम् अङ्गरागो अवि योजन लक्षत्रिय उपलप्यमानस्त्रिभिः लक्षयैकसुः राशिनत्वादशानुपङ्क्ते यदि न वक्रेण अपि वर्तते प्रायेण अशुभग्रहो अहंसः तदो वृष्टात् त्रिलक्षयोजनान्तर्गतो त्रिलक्षयोजनान्तर्गतो भगवान् बृहस्पतिर्यैकस्मिन् रासो परिवत्सरं चरति यदि न वक्रः स्यात् प्रायेण अनुकूलो ब्राह्मणकुलस्य अधो वृष्टात् योजन लक्षत्वयात् प्रदीयमानः शनैश्चर यैकस्मिन् रासो त्रिंशन्मासान् विलम्बमानः सर्वान् एव अनुवर्जयति तावद्भिः अनुवत्सरैः प्रायेण हि सर्वेषाम् अशान्तिकरः तद् उत्तरस्मात् ऋषयम् 11 लक्षयोजनान्तरे उपलप्यन्ते ये लोहनम समनुभावयन्तो भगवतो विष्णुर्यत्परमं पदमं प्रदक्षिणं प्रक्रमन्ति श्री हरे नमः शर्मः गोपिका जीवनस्मरणं गोविन्द गोविन्द अथ त्रयोविंशोऽध्यायः शिशुवाच अथ तस्मात् परतस्त्रयोदश लक्षयोजनान्तरतो यत्र विष्णुः परमं पदम् अभिभजन्ति यत्र महाभागवतः ध्रुव औत्तानबाधिर् अग्निनेन्द्रेण प्रजापतिना कश्यपेन तर्पेण च समकालयुग्भिः स बहमानं दक्षिणतः क्रियमाणः इदानीमभिः कल्पजीविनाम् आजीव्य उपास्ते तस्यैः अनुभव उपवर्णितः स हि सर्वेषां ज्योतिर्गणानां ग्रहनक्षत्रादीनाम् अनिमिषेण व्यक्तरमहस भगवतः कारणः ब्राह्म्यमाणः स्थाणुर्वाष्टम्ब ईश्वरेण विहितः सस्वत् अवपासते यदा मेढस्तम्भः आक्रमण पशवः संयोजिता स्त्रिभिः सवर्णर्यदा स्थानमण्डलानि चरन्त्येवं भगवना ग्रहादय एतस्मिन् अन्तर्बहिर्योगेन कालचक्र आयोजित ध्रुवम् एवावलम्ब्य वायुनोदीर्यमाण आहल्पान्तं परिसंक्रमन्ति नवसि यथा मेघः सेनादयो वायुवशः कर्मसारथीय परिवर्तन्ते ये ते ज्योतिर्गणः प्रकृतिपुरुष संयोग अनुगृहीतः कर्मनिर्मितगतिः भुविन्न वदन्ति केचन ज्योतिरनेकं शिशुमार संस्थानेन भगवतः वासुदेवस्य योगधारणयाम् अनुवर्णयन्ति यस्य पुश्चक्रे अवाकशिरसः कुण्डलीभूतदेहस्य ध्रुवः उपकल्पितस्तस्य लाङ्गूले प्रजापतिरग्निरिन्तः धर्मम् इति उच्चमूले गतातः विततः च गत्यम सप्तऋषि तस्य दक्षिणावर्त कुण्डलीभूतशरीरस्य यान् उदगयनानि दक्षिणपार्श्वे तु नक्षत्रान् उपकल्पयन्ति दक्षिणायनानि तु सव्ये यतः शिशुमारस्य कुण्डलाभसन्निवेशस्य पार्श्वयोरुभयोरप्यवयवाः समसंख्या भवन्ति पृष्ठे त्वचवीति आकाशगंगा चोदरतः पुनर्वशुभुष्यः दक्षिणवामयोः शून्योरात्रश्लेषे च दक्षिणवामयोः पश्चिमयो पादयोर् अभिजितोत्तराषाढे दक्षिणवामयोर्नासिकयोर् यथा संख्यमं श्रवणपूर्वाषाढे दक्षिणवामयोर्लोचनयोर्धनिष्ठ मूलं च दक्षिणवामयोः कर्णयोर् महादिन्यष्ट नक्षत्राणि दक्षिणायनानि वामपार्श्वमङ्घ्रिषु युञ्चते तथैव मृगशीर्षादीन् उदकयनानि दक्षिणपार्श्वमङ्घ्रिषु प्रातिलोम्येन प्रयुञ्चित सदविषाज्येष्टे स्कन्धयोर्दक्षिणवामयोर्न्यसेते उत्तराहण अपगस्तिरदराहणो यमो मुखेषु चाङ्गारकः शनैश्चर उपस्थितिः बृहस्पतिः ककुति दक्षस्यादित्यो हृदये नारायणो मनसि चन्द्रो नाप्यं भूषण स्तनयो अश्विनो बुधः प्राणापाणयो राहुर्कलः केतवः सर्पाङ्गेषु रोमसु सर्वे तारागणः एतद्हैव भगवतो विष्णुः सर्वदेवतामयमरूपम् अहरः सञ्जायम प्रयदो वाक्यदो निरीक्षमाण उपदिष्टेद नमो ज्योतिर्लोकाय कालाय नाय अनिमिषं पदये महापुरुषाय अविधिमहीति रहस्यतारामयमादिदैविकं पापावहममन्त्रकृतं त्रिकालम्
नमस्यत स्मरदो वा त्रिकालम नमस्येत तत्काल जमासु पापम श्री हरे नमः शरण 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 गोपिका चरण स्मरण गोविंद गोविंद। अध चतुर्विंशत्यः शिशुवाच अधस्तस्थ सवितुर्योचनायुते स्पर्पाणुर्नक्षत्र शरदित्येके सो असो अमरत्वं ग्रहत्वं चालपदः भगवत् अणुगम्पयः स्वयम् असुरापसद सैमिकेयः ह्यदतस्कस्तस्य ताद जन्मकर्मणि चोपरिष्टात् वक्ष्यामः यदस्तरणिर्मण्डलम् प्रदपदस्य तत्विस्तरतः योचनायुधम् आचक्षते द्वादश सहस्रम सोमस्यः त्रयोदश सहस्रम राहुर्यः पर्वणिः तत् व्यवधान कृत वैराणबन्धः सूर्यचन्द्रमसौ अभितावति सन्निसाम्यो उभयत्रापि भगवता रक्षणाय प्रयुक्तम सुदर्शनं नाम पाहवतम तैतमस्त्रम तद्देजसा दुर्विषकं मुहुः परिवर्तमानम् अप्यवस्थितो मुहूर्तम् उद्विजमानः सहित हृदय आरादेव निवर्तते तत्पुराहमिति वदन्ति लोकाः। ततः अधस्तात् सिद्धचारण विद्याधरणम सदनानि दापनमात्रयैव ततः अधस्तात् यक्षरक्ष पिशाच प्रेतबोधगणानां विहारजरमन्तरिक्षं यावत् वायुः प्रवादिः यावन्मेघा उपलप्यन्ते ततः अधस्ताच्चादयोजनान्तर इयं पृथिवीः यावत् अंशं वासस्येन सुवर्णादय पदत्रिप्रवरा उत्पतन्तीति उपवर्णितम् भूमिर्यदा सन्निवेशापस्थानम् आवणिरप्युतस्तात् शब्दविवरः एकैकशो योजनाः युगान्तरेण आयाम विस्तरेण उपक्लुप्ता अतलं वितलं सुतलं तलातलं महातलं सतलं पातलमिति एतेषु हि विडस्वर्गेषु स्वर्गात् अत्यधिकं कामभोगैश्वर्यानन्द बोधि विभूतिभिः सुसमृद्ध भवनोद्यानक्रीडं विहारेषु दैत्यदानवगात्रवेय नित्यप्रमुदिता अनुरक्तं खलत्रापत्यबन्धु सुहृत् अनुचरा गृहपदयम् ईश्वराप्त्याप्रति हतकामा माया विनोदा निवसन्ति येषु महाराजमयेनः मायाविनः विनिर्मितः पुरोः नानामणि प्रवर प्रवेग विरचित विचित्र भवनं आहार गोपुर सभा चैत्यं चत्वरायतनादिभिः नागासुरं मिथुनं पारावत सुखसारिकाकीर्ण कृत्रिम भूमिभिर्विवरेस्परं गृहोत्तमैः समलङ्कृतश्चकासति उद्यानानि चादितराम वाणयन्त्रयानन्तिभिः कुसुमबलस्तबकं सपकया आवणत रुचिरं लताङ्गालिङ्गितानां समिदन विविध विखङ्कम जलाशयानाम् अमलजलापूर्णनम जशकुलोल्लङ्घन क्षुभित निरनीरज कुमुद कवलय कक्लार नीलोद्बल लोहित शतपत्रादिवनेषु कृतनिकेत नानामेघ विहाराकुल मधुरं विविध स्पनादिभिर् इन्द्रियोत्सवैर् अमरलोकश्रियं मदिसहितानि यत्र पावन भयम् अहोरात्रादिभिः कालविभागमुपलक्ष्यते यत्र महाहि प्रवरशिरोमणयः सर्वे तमः प्रपादन्ते न वा एतेषु पसतम दिव्यौषधी रसायना अन्नपानस्नानादिभिः आदयो व्याधिः बलिबदलजलादयश्च देहवैपन्य दौर्गन्ध्यस्पेद क्लमक्लानिरिति वयो अस्वस्थाश्च भवन्ति न हि तेषां कल्याणानां प्रभवति कुतश्चन मृत्युर्विना भगवद्देजसश्चक्रपदेशात् यस्मिन् प्रविष्टे असुरवधूनां प्रायः पुंसवनानि मया देवश्रवन्ति पतन्ति च अदा तले मयपुत्रासुरः बलः निवसति येन बाह्यैः सृष्टा षण्णवतिर्मायः कश्चनात्यापि मायाविनः दारयन्ति यस्य च चुम्बमाणस्य मगतस्थैः श्रीगण उदपत्यन्त स्वैरिण्य कामिन्यः पुंसल्य इति वै विलायनम प्रविष्टं पुरुषं रसेन
खड्गाख्येन साधयित्वा स्वविलासावलोकन अवलोकन अनुरागस्मित संलापो उपगोहणादिभिः स्वैरं किलः रमयन्ति यस्मिन् उपयुक्ते पुरुष ईश्वरः अहमसिद्धः अहम् इत्यायुधयो आयुधमहागजबलमात्मन् आत्मानम् अभिमन्यमाण कथ्यते मदन्तैव ततः अधस्तात् वितले हरो भगवान् हाडकेश्वरः स्वपार्षद बोधगणाव्रतः प्रजापति सर्गोपब्रह्मणाय अवोभवन्य सह मिथुनी पूत आस्ते यतः प्रवृत्तः सरिप्रवरः हाडकी नामः भावयोर्विजनः यत्र चित्रबाणं मातरिस्मन समित्यमाण ओजसा पिपति तन्निष्ठ्योदम हाडकाख्यम सवर्णं भूषणेन असुरेन्द्र अवरोधेषु पुरुषा सह पुरुषीभिः धारयन्ति तदा अधस्तात् सुतले उदरसभा पुण्यश्लोको विरोचनात्मजो बलिर्भगवत महेन्द्रस्य प्रियम चिकीर्षमाणेन आदित्यर्लब्धकायो बुद्धः बडुवामन रूपेण पराक्षिप्तलोहत्रयो भगवत् अनुकम्पयैव पुनः प्रवेशित इन्द्रादिषु अविद्यमानया सुसंवृत्तिका श्रियाभिचिष्टं स्वधर्मेण आराधकंस्तमेव भगवन्तम् आराधनीयम् अपगत सात्वस आस्ते अधुनापि नो एवैतत् साक्षात्कारो भूमिदानस्य यत्तद्भगवत्यशेष जीवनिकायाणम् जीवबोधात्मबोधे परमात्मने वासुदेवे तीर्थतमे पात्र उपवन्ये परया श्रद्धया परमादर समाहितमनसा सम्प्रतिपादितस्य साक्षात् अभोर्गद्वारस्य यत् बलि निलयैश्वर्यम् यस्यः भावशुद्धपतन स्वस्खलनादिषु व्यवसः सफलन नामापि गृह्णन् पुरुषः कर्मबन्धनमञ्जसा यदनोति यस्य हैवः प्रतिपादनम् मुमुक्षवो अन्यदेवो उपलभन्ते तद्भक्तानाम् आत्मपदम् सर्वेषाम् आत्मदैव नभिः भगवान् नूनम् अमुष्याणुजक्रः यत्तुत पुनरात्मा अनुस्मृति मोषणम् मायामये वैकैश्वर्यम् एव मायामयं भोगैश्वर्यम् एव तनुतेति एतद्भगवता अधिगतान्य उपवने उपायेन याञ्छलेन अवहृतस्व शरीर अवशेषितलोहत्रयोः पर्णपाशश्च सम्प्रतिमुक्तगिरितर्यम् चापवित्त यदि होवाच नूनं पदायम भगवान् अर्थेषु नः कृष्णस्ततः यो असौ इन्द्रियस्य चचिपः मन्त्राय पतः एकान्ततः बृहस्पतिस्तम् अधिहाय स्वयं उपेन्द्रेण आत्मानं अयाचदात्मनश्चाशिषो नो ये वः तद्दास्यमति गम्भीरवयसः कालस्य मन्वन्तरपरिवृत्तम् क्रियल्लोकत्रयमिदम् यस्यानुदास्यम् एवास्मत् पितामह किल प्रयत्नतु स्वपित्र्यम् यदुदाहुदो वयम् पदमुद्दीयमानम् भगवत परमिति भगवतो वरते कलः स्वपितरि तस्यः महानुभावस्य अनुपदम् अमृजित कषाय को वास्मत्वित् यतः परिहीनं भगवत् अनुग्रह उपजिगमिष्यतीति तस्य अनुचरितम् उपरिष्टात् विस्तरिष्यति यस्य भगवान् स्वयम् अहिरजगत् उदनारायणोद्वारिः कदा पाणिरापतिष्ठते निजजनानुकम्पितहृदयो येनाङ्गुष्ठेन पद रसगन्तरो योजनायुधम् दिग्विजय उच्चाटितः तदो अधस्तत् कलादले मयो नाम दानवेन्द्र स्त्रीपुराधिपतिर्भगवता पुरारिणा त्रिलोकीशम् चिकीर्षुणा निर्दग्धस्वरत्रयस्तत्तत् प्रसादान् लब्धपदो माया विना आचार्यो महादेवेन परिरक्षितो विगतसुदर्शनवयो महीयते अद अधस्थान महातलिः कात्रपेयानम् सर्वाणाम् नैगासरसंकृतपसो नाम गणः कुहगतक्षक काळीयसुसेनादि प्रधान महाभगवन्त पदत्रिराजाधिपतेः पुरुषावाहात् अणवरदमुत्थजमानः स खलत्रापत्य सुहृत् कुटुंब संगेन क्वचित् प्रमत्ता विहरन्ति तदा अधस्तातले तैतैः दानवः पाणयो नाम निवातकवचः कालैः हिरण्यपुरवासिन इति वेदप्रत्यनीक उत्पत्त्य महोजसो महासाहसिनो भगवत सकललोह अनुभावस्य हरेरेव तेजसा प्रतिहत
बलाबलेव विलेशया इव वसन्ति ये वै सरमयन्त्रतुत्या वाग्भिर्मन्त्रवर्णाभिरिन्द्रात् पिप्यते तदा अधस्तात् पाताले नागलोकपतियो वासुकी प्रमुखः संघकुलिक महासंघस्वेद धनंजय धृतराष्ट्र संघचूड कंबलाशु अवध कंबलाशुपतर तद पदरे कंबलाशुपतरे देवदत्तादयो कंबलाशुपतरे देवदत्तादयो महाभोगिनो महावर्ष निवसन्ति येषामु हवै पंचसप्तदश शब्दसहस्रशेषाणां फणासु विरचितः महामणयो रोजिष्णवः पादाल विविध तिमिर निखरम स्वरोचिष विदमन्ति பெஸ்ட் என்னன்னா நாம சங்கீதம் பண்றது தான் பெஸ்ட். மூலப்பாராயணம் படிக்கிறத விட நாம சங்கீதம் பண்றது தான் பெஸ்ட். அதே பலன் தான். மூலப்பாராயணம் படிச்சா என்ன பலனோ அதே பலன் தான் நாம சங்கீதம் பண்ணலாம். அழகா ஈஸியா நாம சங்கீதம் பண்ணிட்டு போயிடலாம். இது ரொம்ப கஷ்டம். பாகவத பாராயணம் பண்ணது ரொம்ப ரொம்ப கஷ்டம். படிக்க தெரிஞ்ச நம்மளுக்கே கஷ்டப்படுது அப்படின்னா புரிஞ்சுக்கணும். பெஸ்ட் என்னன்னா நாம சங்கீர்த்தனம் பண்றது ஈஸி. ஹரே கிருஷ்ண ஹரே ராமன் சொல்றது இல்லாட்டி ராமராமன் சொல்றது ஹரே ராம ஹரே கிருஷ்ணன் சொல்றது ரொம்ப ஈஸி. அதை சேர்த்து போயிடலாம் மூலப்பாராயணம் படித்து காட்டிடலாம். சரி, அத பஞ்சவிंशत्यः श्रीशुकोवाच दस्य मूलदेशे 30 योजन सहस्रान्तर आस्ते या वै कलः भगवदस्तामसि समाख्यादानन्द यदि सत्वदीयः दृष्टदृश्ययोः सङ्घर्षणम् अहम् इत्यभिमानलक्षणम् यम सङ्घर्षणम् इत्याचक्षते यस्येदं श्रीमण्डलम् भगवतः अनन्तमूर्तेः सहस्रशः यस्मिन्नेव शीर्षाणि शेषणे प्रतिकृतयमाणमस्यत्तैवः लक्ष्यते यस्यः वायुतम कालिनोपसञ्जिहीर्षतो अमर्षविरचितं वचनप्रमत्तु भ्रुवोरन्तरेण साङ्घर्षणो नाम तत्र एकादशभ्यो हस्तयक्ष स्त्रीशिगम सोलमुत्तं वयन् उदतिष्ठत् यस्याङ्गकमलं विफल अरुण विशद नगमणिषण्डमण्डलेषु अहिपतय मंडलेषु अहिपतय सह सात्वदर्शवे एकांत भक्तिर्योगेन नमन्तः स्ववदनानि परिस्मरत् कुण्डलं प्रभामण्डितं गन्धस्थलानि अतिमनोहाराणि प्रमुदितमनसः कलुः विलोकयन्ति यस्यैव हि नागराजकुमारी आशिषा आशासानाश्चार्वङ्गवलय विलसित विशद विपुलधवल सुखक रुचिरभुजम् अजुतस्तम्भेषु अहुरु चन्दन कुङ्कुम अङ्गानलेपेनावलिम्बणमाणस्तत् अभिमर्षणोन्मदितं हृदयमहरध्वजावेश अरुचिर ललितस्मितस्मितस्ततनुरागमद मुदितमद विकुर्नित अरुणं करुणावलोकनयन वदनारविन्दं सदृढं कलह विलोकयन्ति स एव भगवान् अनन्त गुणार्णव आदिदेव उपसंहृतम् अश्वरोषावेगो लोहाणं स्वस्तियास्ते जायमाण सुरासुरेरघ सिद्धगन्धर्व विद्याधरः मुनिगणैः अणवरद मदमुदित विकृतं विक्मललोचनः सुरलितः मुखरिकामृतेन आप्यायमाण स्वपार्षद विबुधं योधपतीन् अपरिमलान रागं नवतुलसीकामोद मद्वासवेनं मतिन् मधुकर प्रादम मधुकर गीत श्रियम वैजयन्ति स्वाम वनमालम नीलवास एककुण्टलो हलकगुति कृत सुपक संतर पुजहो भगवन् माहेन्द्र वारणेन्द्र यत् काञ्चनी इव काञ्चनीं कक्षाम् उदार लीलो विभक्ति ये एषः एव मनुश्रुतः ध्यायमाणो मुमुक्षुणा अनधिकाल कर्म वासना कृदितम् अविद्यामयम हृदय हन्तिम सत्वजस्तमोमयम अन्तर्थ हृदयम गतः आसु निर्विनत्ति तस्यानुभावान् भगवान् स्वयं बहुनारद सगतं पूर्णः सभायाम ब्रह्मणः संश्लोकयामास उत्पत्तिस्थले लयहेतवो अस्य कल्पः सत्पात्यः प्रकृतिगुणः यदीक्षया आसन् यत्र बन्धुम् अकृतम यदेकमात्मन् नानादात् कदमो वेदग्धस्तिकपत्म मोत्तन्न पुरुकृपया बभार सत्तम संसत्तम सदसदिदम विपादि यत्र यल्लिलम भगवतिर आदिते
अणुमध्यमादातमस्वजनम् आणांशो उदारविद्य यन्नाम शतमणुकीर्तयेत् अकस्मातार्थो वा यदि परिदः प्रलम्बनात् वा हन्त्यमः सपदिः ऋणाम् अशेषमन्यमखम् शेषात् भगवतः आश्रयेण मोक्षः मोत्यनर्पितम् अणुबद्ध सहस्रमुत्नो भूगोलम सगिरि सरत् समुद्र सत्वम आणन्त्यादनिमिदं विक्रमस्य भुम्नः को वीर्यान् अधिगणयोत् सहस्रजिह्वः एवं प्रभावो भगवान् अनन्त तुरन्त विद्योरु गुणानुभावः मूलरसहस्रः आत्मतन्त्रः यो लोहिस्वामविस्थितये विभक्ति यदाख्यवेह द्रविरवगन्तव्यः गतयोः यदा कर्म विनिर्मितः यदोपदेशम् अनुवर्णितः कामान् कामयमाणैः एतावदिर्हि राजनवंशः प्रवृत्तिलक्षणस्य धर्मस्य विभागगतये वचा विसदृश यदा प्रश्नम व्याचक्ये किमन्यत् कथयाम इति श्री हरि नमः शरण शरण नमः गोपिकार्जुन गोविंद गोविंद அடுத்து நரகலோக வர்ணனை. அது அப்புறம் படிக்கலாம். அதை படிச்சா நரக ஜாதனை வராதுன்னு சொல்றாங்க. ராம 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 ராம. ஸ்ரீ ஹரே நமஹ ஸ்ரீ ஹரே நமஹ ஸ்ரீ ஹரே நமஹ கோபிகா ஜீவன ஸ்மரணம் கோவிந்த கோவிந்த. अदषड्विंशोऽध्यायः नरकवर्णने. अदषड्विंशोऽध्यायः राजोवाच महर्षे यदत् वैचित्र्यं लोकस्य कथमिति. ऋषिरुवाच त्रिगुणत्वात् कर्तुः शक्तयः कर्मगतयः प्रजक्विदा सर्वा एव सर्वस्य तारतम्येन भवन्ति. अदेदानीं प्रतिषिद्धं लक्षणस्य अधर्मस्य तदेव कर्तुः शक्तायः वैशादृश्यात् कर्मफलं वैशदृशं भवति वा क्षणात्यभिद्यया कृतकामानां तत्परिणाम लक्षणाश्रुतयः सहस्रशः प्रवृत्ता स्तासाम प्राचुर्येण अनुवर्णयिष्यामः. राजवाच नरकानाम भगवन् किं देवदेशविशेष अथवा बहिस्त्रिलोक्य आहस्वित् अन्तराल इति. ऋषिर्वाच अन्तराल एव त्रिजगत्यास्तु दिशि दक्षिणस्याम् अधस्तात् भूमिरुपरिष्टाश्च जलात्यस्याम् अग्निष्पातादयः पितृगणाम् विशेषपाणाम गोत्राणाम परमेण समातिनः सत्यः एवाशिषः आशासाना निवसन्ति यत्र वाव भगवान् पितृराजः वैवस्वतः स्वविषयमप्राविदेश स्वपुरुष जन्तुषु सम्बरेदेषु यथा कर्मावत्यम दोषमेव अनुल्लङ्घितं भगवच्चासनः सगुणः तमं धारयति. तत्र हैके नरकान् एकविंशतिं गणयन्ति. अथ दांस्तेः राजन्नामरूपं लक्षणतः अनुक्रमिष्यामस्तामिश्रो अन्धतामिश्रो रौरवो महारौरवः कुम्भिभागः कालसूत्रम् अशिवत्रवणम् सोगरमुखम् अन्तकोपः कृमिभोजनः सन्तप्तसूर्मि वज्रखण्डक शाल्मलि वैतरणी भूयोधः प्राणरोधो वृषसनम नलापक्षः सारमे यात् अणमवीचि रयपाणमिति किञ्च शारगत्तमो लक्षो गणभोजनः सोलप्रदतन्तसुखो अवड निरोधनः पर्यावर्तन सूचीमहम् इत्याष्टाविंशति नरका विविधा यातना भूमयः. तत्र यस्तु परवित्तावत्य खरत्राण्यावहरति स हि कालपाशुपत्तो यमपुरुषै अधिभयानकस्तामिश्रे नरके बाणन् निपात्यते. अणसना उदबाणतण्डदाडन सन्दर्शनादिभिर्यातनाभिर्यात्यमानो जन्तुर्यत्र कस्मलम् आसादितः एकतैव मूर्छामुपयाति तामिषप्राये. एवमेव अन्धतामिषे यस्तु वञ्चयित्वा पुरुषमदारादीनुपयुक्ते यत्र शरीरे निपात्यमानो यातनास्तो वेदनयः नष्टदृष्टिश्च भवति यतः वनस्पति मूलस्तस्मात् अन्धतामिश्रं तम् उपदिशन्ति. यस्ते वा एतत् अहमिति ममेदमिति भूतद्रोहेण केवलं स्वकुटुम्बम् एव अनुदिनं प्रपुष्णादि स तदिह विहाय स्वयमेव तदशुभेन गौरवे निबदति. यत् यदि वामुना विहिंसिता जन्तवः परत्र
यमयातनाम् उपगतं तदेव रुरवो भूत्वा तथा तमेव विहिंसन्ति तस्मात् रौरवम् इत्याहुरिति सर्वात् अधिक्रूर सत्त्वस्य उपदेशः एवमेव महारौरभो यतः निपतितम पुरुषम क्रव्याद नामरुरवस्तम क्रव्येन घातयन्ति यः केवलं देहं वरः यस्तिह वा उक्रः पशुन पक्षिणो वा प्राणदम् अवरन्त यदि तम अवगरणम पुरुषादेराभि विगर्हितममुत्रं यमानुचरः कुम्भिभागे तप्ततैलः उपरन्तयन्ति यस्तिह पितृविप्रब्रह्मदृक् स कालसूत्र संज्ञके नरके अयुतयोजनं परिमण्डले ताम्रमये तप्तकलेः अग्न्यार्काभ्याम् अधितप्यमाणे अभिनिवेशितः षट्पिपासाभ्यामर्चः दह्यमाण अन्तर्बहिर्शरीर आस्ते शेदे चेष्टते अवतिष्ठति परितावदिच्च यावन्ति पशुरोमाणि तावत् वर्षसहस्राणि यस्त्वगभिः न च वेद पदार्थ अनापत्यपकदः आखण्डम चोपकदस्तम् असिवत्रवणं प्रवेश्य कषया प्रहरन्ति तत्र हासाविदस्ततः दावमान उपयतो तालवना असिवत्रैश्चित्यमाण सर्वाङ्गो हा हदो अस्मीतिः परमयः वेदनया मूर्छितः पदे पदे निबदति स्वधर्मः पाखण्डानुगतं फलं भुङ्क्ते यस्त्विह वै राजपुरुषः वा अदन्त्ये दण्डं प्रणयति ब्राह्मणे वः शरीरदण्डं स पापी यान् नरके अमुत्र सुहरमुखे निपतति तत्रादिबलिरे विनिष्पेष्यमाण अवयवो यदैवेहेक्षु गण्ड आतस्वरेण स्वर्णयन् वचनमूर्छितः कस्मणमुपगतो यदैवेह दृष्टदोष उपवृत्ताः यस्त्विह वै बोधानाम् ईश्वरो उपकल्पितं वृत्तीनाम् अविविक्तपरव्यदानां स्वयं पुरुषो उपकल्पितं वृत्तिर्विविक्तपरव्यदो व्यदामाचरति स परत्रान्तको वे तत् अभिद्रोहेण निबदति तत्र हासव तैर्जन्तुभिः पशुमृगपक्षिसरीसृभैर्मशगयूगा मद्गुण मक्षिकादिभिर्ये के चाविद्रुक्तास्तैः सर्वतः अविद्रुह्यमाणस्तमसि विहतनिद्रानिवृत्तिरलप्तावस्थानः परिक्रामति यथा कुशरीरे जीवः यस्तिह वा असंविभज्यास्नादि यत्किञ्चिनोपणतं मणिर्मिदपञ्चयज्ञो वायस संस्तुतः स परत्र कृमिभोजन नरकादमे निबदति तत्र शतसहस्रयोजने कृमिगुण्डे कृमिभूतः स्वयं कृमिर्वीर्येव भक्ष्यमाणः कृमिभोजनो यावत् प्रतापत् प्रहुदादो अनिर्वेशमानम यादयदे यस्त्वेहैस्तेयनः स्मरत्वा हिरण्यदिनिः ब्राह्मणस्य वा अवहरत्यन्यस्य बाणापति पुरुषस्तममुत्र राजन यमपुरुष अयस्वयर अग्निबिड्डः सन्दंशैस्त्वचि निष्कुशन्ति यस्तिखवा अहं याम श्रियमहं याम वा पुरुषमयोषित् अभिगच्छति दावमुत्रकशयः दाडयन्तस्तिक्मया सूर्यः लोहमय्या पुरुषमालिङ्कयन्ति श्रियं च पुरुषस्वरूपया सूर्या यस्त्विह वै सर्वाभिगमस्तममुत्र नरये वर्तमानं वज्रखण्डकशाल्मलीम् आरोप्य निष्कर्षन्ति यद्विह वै राजन्या राजपुरुषावः अपाखण्ड धर्मसेतुर्भिन्दन्ति ते संभरेत्यः वैतरण्यं निबदन्ति भिन्नमर्यादास्तस्यां नर्य परिघाभूतायम् अत्यम यादो गणरीतस्ततो भक्षमाणा आत्मना न वियुज्यमानाश्चासुभिर्मुह्यमाणाः स्वागेन स्कल्पभागम् अनुस्मरन्तो विन्मुत्र पूयसेवनिदं केशनः अस्ति मेदो मांसावसावाहिन्यम् उपतप्यन्ते यत्विह वै वृषलीपतयोः नष्टशौचा आचार नियमस्त्यक्तलज्जाः पशुचर्यां चरन्ति ते चाभिप्रेत्यः भूय विन्मूत्र श्लेष्ममूलापूर्णार्णवे
निबदन्ति तथैवादि विवत्सितमश्नन्ति एते हविः स्वगतपदयो ब्राह्मणादयो बृहया विहार आदित्य च मृगान् निघ्नन्ति ताडभिः संवरेथं लक्ष्यबोधान् यमपुरुषा यशुभिर्विद्यन्ति एते हविः ताम्बिकः तम्बयज्ञेषु पशून् विशसन्ति दानमुष्मिन् लोके वैशस्य नरके पतितान् निरयपदयो यादयित्वा विशसन्ति यस्ते हविः सवर्णं वाजं तेजोरेदः पायुयदिः काममोहितस्तं पावकृतममुत्र रेदकुल्यायां पातयित्वा रेदः सम्पाययन्ति येत्विह रेदः सम्पाययन्ति ये हविः तस्य वः अग्निता नरदगामणसर्तान् विलम्बन्ति राजनः राजबडः वा तांशाभिः परेत्यः यमदूतः वज्रदंशाः स्पाणः शब्दसदानि विंशतिश्च सर्वसं खादन्ति यस्ते वा अनृतमवदतिः साक्षिः द्रव्यविनिमये दाणिः वा कथञ्चित् स वै प्रत्यः नरकः अविचमत्यत क्षिरा निरवगासे योजनसदोत्सायात् गिरिमूर्तः संवाद्यते यत्र जलमेवः स्थलम् अस्मपृष्ठम् अवपासते तदवीचिं मत्तरसो विसर्जमाण शरीरो न प्रियमाणः पुनरारोपितो निबुदति यस्ते विप्रः राजन्यवैश्यवः सोमवेदस्तत्कालत्रमवासुराम तदस्ताभिवः प्रकृति प्रमादतस्तेषामनरयम निदानं मुरसि वदा आक्रम्यास्ये भक्ष्णिना द्रवमाणम् आश्नाय समनिषिञ्चन्ति आदशः यस्ते गवः आत्मसंभावनेन स्वयमदमो जन्मदव वित्याचार वर्णाश्रमवदो हरियसो न बहुमन्येदस मृतक एव पुनर्मृत्वां शार्गत्यमे शरीः अभक्षिरा निपादितो तरन्तयातनः स्यश्नुते यद् हविः पुरुषः पुरुषमेतेन यजन्ते याश्च स्त्रियोन्नृपशून् खादन्ति दांस्यते पशव इव निखता यमसतनिः यातयन्तो रक्षोगणः सौनिका इव स्वदिनावधायासुक पिबन्ति नृत्यन्ति च गायन्ति च हर्ष्यमाणः यदेह पुरुषादाः यद्विह वा अनागस्वारञ्जः ग्रामे वा वैशम्भै उपविशम्भय्य यजे विशुन् सोलसूत्रादिशुभ प्रोदान् प्रणनगतया यादयन्ति ते अपि च प्रत्यः यमयातनासु सोलादिषु प्रोदात्मनः श्रुतभ्यां चापि हदा कङ्गपडादिभिश्चेदस् हदस्तिक्मदुण्डैरम् आहन्यमाणम् आत्मसमणं स्मरन्ति यद्विह बोधान् उद्वेजयन्ति नरावल्पणस्त्वभावा यदा तन्तशोकास्ते अविद्प्रत्यः नरकः तन्तशोकाख्ये निबदन्ति यत्र नृपः तन्तशोकः पञ्चमुखः शब्दमुखः उपसत्य कसन्ति यदा विलशयान् ये त्विहवा अन्दावडुको स्थूलगुहादिषु बोधानि निरुन्तन्ति तथा मुत्रः तेषु एव उपवेश्य सागरेण भक्षिणः तोमेणः निरुन्तन्ति यस्त्वहवा अदितीन् अप्यगतनवः गृहपतिर् असकृत् उपगतम् अन्युर तितक्षुरिव पापेन चक्षुषा निरीक्षते तस्य चापि नरैः पापदृष्टिर्राक्षिणी वज्रदुण्डा पुत्रः काकबडादयः प्रसख्योर्बलात् उत्पादयन्ति यस्त्वहवा अर्च अभिमतिर् अहङ्कृतिस्तिर्यक् प्रेक्षणः सर्वदा अभिविशङ्की अतव्ययनाशचिन्तकः पशुशुष्यमाण हृदयवदनो निर्वृतिम् अनवगतो यः इवात्तम् अभिरक्षति चाभिप्रेत्यः तत्त्वपदानोत्कर्षण संरक्षण समणग्रहः सूचिमुखे नरकः निबदति यत्रः वित्तग्रहं पापपुरुषं धर्मराजपुरुष वायकायवः सर्वतो अङ्केषु सूत्रैः परिवयन्ति एवं विधा नरकः यमालये सन्ति सदसः सहस्रशस्तेषु सर्वेषु च सर्वः एव अधर्मवर्तिनो ये केचित् इहोदिता अनिदिताश्च आवनिपते पर्यायेन यशन्ति तदेव धर्माणवर्तिन इतरत्र इह तु पुनर्भवेत् उभयस्य शाप्यां निविशन्ति निवृत्तिलक्षणमार्गः आदावेव व्याख्यातः एतावन्नेव अन्नकोशो यच्चतुर्दशतः पुराणेषु विकल्पित भवकीयते यत्तत् भगवतः नारायणस्य साक्षान् महापुरुषस्य स्तविष्टं रूपम् आत्ममाया गुणमयम्
अनुवर्णितमातृतः पडदिः शृणोति शापयदित्स उपकेयं भगवतः परमात्मनः अग्राह्यमपि शत भक्ति विशुद्धं विशुद्ध बुद्धिर्वेद स्वस्थस्थूलं तदा सूक्ष्मं रूपं भगवतो यदि स्थूलं निर्जितमात्मानं शनैः सूक्ष्मं दिया दयतीति बोधविवर्ष सरितात्रिनभ समुद्र पादाल नरकपाखणलोक संस्था गीता मया तपः नृप अद्भुतम् ईश्वरस्य स्थूलं बहु सकल जीव निकायताम् इति श्रीमद्भागवते महापुराणे वैयासिकमष्टसहस्रे पारमस्यां संहितायां पंचमस्कन्धे नरकानुवर्णनं नाम षड्विंशत्ययः इति पंचमस्कन्ध समाप्तः। हरिः ओं तत्सत्। श्री हरे नमः शरण नमः। गोपिका जवनस्मरण गोविंद गोविंद। जय जानिकांत स्मरण जय जय राम राम आंजनेय स्वामी की जय। सीतापति राम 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 ராம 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 ராம. இந்த நாம மகிமையை சொல்ல போகிறது இதுதான் நரக வேதனையிலிருந்து விடுவிக்க போகிறது. அந்த நாமத்தை நம்ம ஆரம்பத்தில் இப்போ பாடிடுறோம். ராமநாமத்தை சீதாபதி ராம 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 ராம். இந்த ராமநாமம் ஒன்று போதும். இப்போ பாகவத பாராயணம் கூட நம்ம எதாவது தப்பா படிச்சிருந்தா கூட நாஸ்தி அஸ்மாத் அதிகம் அப்படின்னு சொல்ற மாதிரி நாம விஷ்ணு சஹஸ்ரநாமம் சொல்லி தான் பூர்த்தி பண்ணுவாங்க. ஏதாவது தப்பு இருந்தால் அந்த நாமம் தான் பரிகாரம் பண்ணும். பாகவதம் படிச்சு முடிக்கும் போதே மூலபாராயணம் படிச்சு முடிக்கும் போதே நாமம் தான் பரிகாரம். அதை நம்ம டைரெக்டாவே நாம சொல்லிட்டு போயிடலாமே. எல்லாத்துலேயுமே சாத்த காலத்துலையும் பார்த்தா முடியும் போது கிருஷ்ணார்ப்பணமஸ்து ஸ்ரீ கிருஷ்ணார்ப்பணமஸ்து அப்படின்னு சொல்றோம். எல்லா விஷயத்துக்கும் பார்த்தா கட்சியில பகவான் நாமத்தான் பரிகாரம். யாகங்களுக்கு யஜ்ஞங்களுக்கு எல்லாத்துக்குமே எல்லா சாத்த காலத்துல தவசம் பண்றாங்க. கடைசியில் முடியும் போது ஸ்ரீ கிருஷ்ணார்ப்பணமஸ்து அந்த நாமம் தான் ஏதாவது மந்திரலோகம் தந்திரம்லாம் சரி பண்ணக்கூடியது. அதே போல் பாகவதம் கூட புராணம். இப்போ நரகவரணம் இருக்கு. நரகவரணம் முடிஞ்சா இந்த அடுத்தது அஜாமில பாக்கியணும் நாம மகிமை சொல்லக்கூடியது. இந்த நரகத்தில் விடுதலை என்னன்னா எதனா தப்பு தவறு இருந்தாலும் நாமா தான். நரகத்திலிருந்து விடுதலை பண்றது நாமா தான் அப்படின்னும் போது அந்த நாமத்துக்கு எவ்வளவு மகிமை பாருங்க. அதை டைரெக்டாவே நாமா சொல்லிட்டு போயிடலாம். மூலபாராயணம் பண்றதை டைரெக்டா நாமா சொல்லிட்டு போயிடலாம். பெஸ்ட். சரி, இப்போ நம்ம அப்படிப்பட்ட பாகவத பாராயணம் பண்ணி முடிச்சா கூட சப்தாக முறையில பின்னாடி என்ன பண்றாங்க, நாம விஷ்ணு சஹஸ்ரநாமம் சொல்லி தான் பூர்த்தி பண்றாங்க. ஏன்னா எதனா தப்பு தவறு இருந்தா அது சரி பண்ணிடும் அந்த நாமாவானது அப்படி சொல்றாங்க இல்லையா. அப்படிப்பட்ட நாம மகிமையை சொல்லக்கூடிய புராணம் எதில் சொல்லிங்கன்னா பாகவதத்துல அஜாமல வாக்கியான மாதிரி ஒரு நாமத்தின் மகிமை இனிமேலும் சொல்ல முடியாது. பாகவதத்தில் சொன்ன மாதிரி அப்படி சொல்லியிருக்கு நாம மகிமையை. இந்த அஜாமல வாக்கியானம் பாகவதத்துல நடுநாயகமாக நெற்றிலை திலகம் போல நடுநாயகமாக மங்களகரமாக இந்த அஜாமல வாக்கியானம் அமைஞ்சிருக்கு. அதை பாராயணம் பண்ணலாம். ராம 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 ராம. सीतापति राम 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 राम. श्री राम संगीतम की जय. आंजनेय स्वामी की जय. गोपिका जीवन स्मरण गोविंद गोविंद. श्री हरे नमः श्री हरे नमः श्री हरे नमः. गोपिका जीवन स्मरण गोविंद गोविंद. जय जानिकांत जय स्मरणम जय जय राम राम. आंजनेय स्वामी की जय. राम राम राम. ओम नमो भगवते वासुदेवाय. श्रीमद्भागवत महापुराणम श्रीमद्भागवत महापुराणम षष्ठ स्कंध प्रथमोध्यायः. राजोवाच निवृत्ति मार्ग आदौ भगवता यथा क्रमयोग उपलब्धेन ब्रह्मणः यद संस्कृतिः प्रवृत्ति लक्षणस्यैव त्रैगुण्य विषयो मुनेः यो असौ अलिनं प्रकृतिर्गुणसर्गः पुनः पुनः आधर्मलक्षणानाः नरकाश्च अनुवर्णिताः मन्मन्त्रस्थ व्याख्यातः अद्यः स्वयंभुव यतः प्रियव्रतत्ताणपदोर वंशश्चरितानि च तीव्रवर्षसमुद्रात्रिनत्युद्यान वनस्पतिन् तरामण्डल संस्थानं भागलक्षणबाणतः ज्योतिषं विपरणं च यदेतम असुचित विभो अधुनेह महाभाग यदीव नरक नरः नाना उक्र यादनान्नेया तन्मे व्याख्यातमर्हसि. श्रीशुकोवाच चेति हैवापचिदों सिद्धिं यदा हसः कृतस्य कुर्यन् मनोक्तिवाणिभिः ध्रुवं सविप्रेत्य नरकानुपैति ये कीर्तिता मे भवदस्तिक्मयादनः तस्मात् परैवास्विक पापनिष्कृतो यदेत मृत्योरभिपत्यदात्मनः तोषस्य तस्वा गुरुलाघवं यदा विषकचिकित्सेत् प्रजां निदानवित्. राजोवाच दृष्टश्रुताभ्यं यत् पापं जानन्नप्यात्मनो अहिदम् हरोदु भूयवेशः प्रायश्चित्त मदो खतम क्वचिन्निवर्तते अवत्रात् क्वचिच्चरति तत्पुनः प्रायश्चित्त मदो अवर्त मन्ये कुञ्चर शौचवत्. श्रीशुकोवाच कर्मणा कर्मणिकारो न ह्यात्यधिकयिष्यते अवित्वत्ताधिकारित्वात् प्रायश्चित्तं विमर्शनं नाशतः पत्यमेवान्नं व्याधिः अभिभवन्ति हि एव नियमकृत्राचन्य शनैः क्षेमाय कल्पते तपसा ब्रह्मचर्येण धमेन च शमेन च
त्यागेन सत्यशौचप्यं यमेन नियमेन च देहवाक्पुत्तिजं धीरः धर्मज्ञः श्रद्धयान्वितः शिवञ्चकं महदपि वेणुकुल्मं विवाणलः केचित् केवलया भक्त्या वासुदेवपरायणः अहं धन्वन्तिकात्स्येन निहारमेव भास्करः न ततः भगवान् राजन भूयेद दवादिभिः यदा कृष्णार्पित प्राणः तत्पुरुष निषेव्य सदृशेन ह्ययं लोके पन्थाक्षेमाहुदोपयः सुशीला साधवो यत्र नारायणपरायणः प्रायश्चित्तानि क्षेत्राणि नारायणपरामुखं न निष्पणन्ति राजेन्द्रसुरा गुम्ब विवाभगः सकर्मण कृष्णपदारविन्तयो निवेशित तत्गुणरागिरैः नदे यमं पाशभृतस्य तत्परान् स्वप्ने अपि पश्यन्ति हि चीर्ण निष्कृताः अथ च उदाहरन्ति व्यमम् इतिहासं पुरातनमधोदानं विष्णुयमयोः संवादस्थं निबोध मे कान्यकुब्जत्व जगश्चित् दास्यपतिमचामलः नाम्ना नष्ट सदाचारो दास्याः संसर्गदूषितः बन्ध्यक्षकैदवश्चौर्यगर्हितं वृत्तिमास्थितः बिभ्रत् कुटुम्बो अशुचिः यादयामास देहिनः एवं निवसतस्तस्य लालयाणस्य तत्सुधान कालः अत्यकान् महान् नष्ट राजन्न नष्टासीत् आयुष समः तस्य प्रवेशपुत्रः दशदेशं तु यो अहुमः बालनारायण नाम्नः पित्रस्य दयितो प्रशम्य न बद्धहृदयस्तस्मिन् अर्भिगे कलभाषिणी निरीक्षमाणस्तलीलां नमोदे चरणौ प्रशम्य मुञ्चण प्रवीण कादन बालकस्नेहयन्द्रितः भोजयन् पायेन मूढः वेदागतमन्तगम स एवं वर्तमानो अज्ञो वृत्तिकाल उपस्थिते पदिं चकार तल एक बाले नारायणाह्वये न पाशास्तं स्त्रीं दृष्ट्वा पुरुषं वृषधारणान् अक्रतुण्डलवोत्परं आत्मानं नेदमा हदान्य दोरे किरणका सक्तं पुत्रं नारायणह्वयं प्लावितेन स्वरेणुच्चैः आजहवाकुलेन्द्रियः संयमयमाणस्य ब्रुवदो हरिकीर्तनम वर्तनाम महाराज पार्षद सकसापदन् विकर्षत अन्तर्हृदय दासीपतिमचामलम् एवं प्रश्यान् विष्णुदः वारयाम सुरोजसा ओच निषेधितास्तांस्ते वैवस्वत पुरत्सरः केयूयं प्रतिशत्तारो धर्मराजस्य शासनं कस्यवा कुत आयातः कस्मातस्य निषेधत किं देव उपदेवा वा यूयं किं सत्यसत्तमः सर्वे पत्फलसाक्षः वेदगौसय्य वाससः किरीटिनः कुण्डलिनो असत्पुष्करमालनः सर्वे च नूत्नवयसः सर्वे चारु चतुर्भुजः तरुणशङ्गासि गदा शङ्खचक्राम्बुजाश्रियः यशविधिमिरालोकः कुर्वन्त स्वेन रोचिषा किमर्थं धर्मबालस्य किङ्करान्नो निषेधत श्रीशुवाच इत्युक्ते हे धर्मधुरेस्तिर वासुदेवोक्तकारिणः दान प्रत्योचः प्रकस्येदं मेघनिह्रादिका गिरा विष्णुदुदावचः यूयं वै धर्मराजस्य यदि निर्देशकारिणः वृद्धधर्मस्य नस्तत्वं यश्च धर्मस्य लक्षणं खादं स्वित्तत्र यदि दण्डः किं वास्यः स्थानमिप्सितं दण्डः किं कारणः सर्वे आवस्वित् कदिचिन्त्रणाम यमदुदावचः वेद प्रणिहितो धर्मः ख्याधर्मस्तत्त्वपर्ययः वेदो नारायण साक्षात् स्वयं परिधि सुषम येन स्वतां यमि भावहारज सत्त्वतमोमयः गुणनाम क्रियारूपर्य विभाव्यन्ते यदा तदम सूर्याग्निः कंपनुद्गावः सोमः संध्याहनि दिशः कं गुहो कालः धर्म इति ह्येते लह्यस्य चक्षुणः एते अधर्मः विख्यातः स्थानं तण्डस्य विज्यते सर्वे कर्माणुरोधिनः दण्डमर्हन्ति कारणः सम्भवन्ति हि पत्राणि विपरीतानि चाणकः कारणं गुणसङ्गो अस्ति देहवान् कर्मकृते यावान् यदा धर्मो वेह समीहितः स एव तत्फलं पुङ्क्तः ततः तावदमुत्र वै यदह देव प्रवरास त्रैविध्यम् उपलप्यते वैचित्र्यात् तथान्यत्राणुमीयते वर्तमानान् ययोः कालः गुण अभिज्ञापको यथा एवं जन्म ययोर्येतत् धर्माधर्मदर्शनम् मनसैव परे देवः पूर्वरूपं विपश्यति अणुमीमांसते अपूर्वं मनसः भगवानचः यदाज्ञस्य तमसः युक्ता वास्ते व्यक्तमेव हि न वेदपूर्वम् अपरम नष्टजन्मस्मृतिस्तदा पंचभिः कुरुते स्वार्थान् पञ्चवेदात् पंचभिः एकस्तः षोडशेन त्रेण स्वयं शब्ददशो अश्नुते तदेतत् षोडशकलमतिलिङ्गं शक्तित्रयं महत् तत् अणुसंस्कृतिमवंशे हर्षशोक भयाति धाम ते यज्ञाजित षट्वर्गो यचन कर्माणि कार्यते कोशकार एवात्मानं कर्मणः आचात्य मुह्यति न हि कश्चित् क्षणमपि चादुदृष्टत्यकर्म कृते कार्यते अभिषकर्मः गुणैः स्वाभाविकबलात् लब्धा निमित्तमव्यक्तं व्यक्ताव्यक्तं भवत्युत यदा योनि यदा व्यजम स्वभावेन बलयसा येषः प्रकृतिसङ्केतः पुरुषस्य विपर्ययः आसीत् स एव न चिरात् येषु सङ्गात् विलीयते अयं हि श्रुतसम्पन्नः शीलवृत्तगुणालयः तदप्रदं मृदुत्तान्तः सत्यभङ्गमन्त्रवत्सुचिः पूर्वाज्ञादिवृत्तानां शुश्रूषु नरहङ्कृतः सर्वबोधसोरसादरमिदवाक्काणसूयकः एकदा शुभवनं द्यातः पितृसन्देशकृतत्वचः आदाय तददे आवृत्तः फलपुष्प समित्कुशान्
तदृश कामेन कंचित चुच्छुत्रम सह भुजिशया पेत्वा चमदमैरैः मदाघोरितनेत्रया मत्तया विष्टदिन्निव्य वेवेदं निरपत्रपम क्रीडन्तमणुकायन्तम हसन्तमणुयान्तिके दृष्ट्वा तम कामलिप्तेन बाहुनः परिरम्भितं जहम हर्षे वसम मनसः सैव विमोहितः स्तम्भयन् आत्मनः यावत् सत्त्वं यदा श्रुतम् न शशाक समादाद मनोमथने वेपितम् तन्निमित्तस्मर व्याज ग्रहकस्तो विचेतनः तामेव मनसा ध्यायेन स्वधर्मात्तिकररामः तामेव तोषयामास पितृयेनार्तेन यावदा ग्राम्यर मनोरमैः कामैः त्वसीदेद यथा तथा विप्रां सौभाग्यमप्रौढाम कौलेह महतिलम्बिताम् वससज्जाचरात् पापः स्वैरण्याभङ्गवित्ततिः यतस्ततच्चोपनिन्ये न्यायदो धनम् बवारास्याः कुटुम्बिन्यः कुटुम्बं मन्दतीरयम् यतसो शास्त्रमुल्लङ्घ्यः स्वैराचार्यगर्हितः अवर्तत चिरं कालमहायुराशुचिर्मलात् तदयनम् दण्डपाणिः सकाशं कृतकल्पिषम् नेष्याम कृतनिर्पेषम् यत्र दण्डेन सुत्यति इति श्रीमद्बाहुदी महापुराणपारमस्य संहितायां षष्ठस्कन्धे अजामिलवाख्याने प्रथमाध्यायः श्रीहरे नमः शरणं नमः गोपिका स्मरण गोविंद गोविंद जय जानकांत स्मरण जय जय राम राम आंजनेय स्वामी की जय आदित्यध्यायः श्रीशोवाच एवं भगवतोदा यमतोदा विभाषितम् उपदाद्यात् तान् राजन् प्रत्याहरणाय कोविदाः विष्णुतोदा वचो अहो कष्टं धर्मदृशामाधर्मः स्पृशते स्पर्शवां यत्र अदन्तेषु अपापेषु दण्डो यत्र यदेव्रता प्रजानां पितरो ये च शास्त्रः साधवः समः यदि स्यात्तेषु वैषम्यं कम्यान्ति शरणं प्रजः यत्यथा चरति शयनतरस् तत्तदीहते न स यत् प्रमाणं कुरुते लोकस्तत्तनुवर्तते यस्याङ्गेश्वर आदाय लोकस्वविधि सुलृतः स्वयं धर्मम् अधर्मं वा न हि वेद यदा पशुः न कथमन्यर्पितात्मानं कृतमैत्रमचेतनं यशम्भणीयो बोधनं सकृणोक्तमर्हति अयं हि कृतनिर्वेशो जन्मकोट्यहासमपि यद्व्याजहारव्यवसः नाम स्वस्तेनं हरेः एदेनैव ह्यगोनो अस्य कृतमस्यात्ताहनिष्कृतम् यदा नारायण येदेन जहात चतुरक्षरम् स्तेन सुरभमित्रतुक् ब्रह्मः गुरुतल्पकः श्रीराजपितृको हन्त ये च पातिकिनो अपरे सर्वेषामप्यहवतम् इदमेव सुनिष्कृतम् नाम व्याहरणं विष्णोर्यतस्तत्विषया मतिः न निष्कृतैरुदितैः ब्रह्मवादिभिः तदा विशुद्ध्यहवान् प्रदादिभिः यदा हरे नाम पतिरुदाहृतस्तदुत्तम श्लोक गुणबलम्पकम् नैकान्तिकम् यतत् कृते अपि निष्कृतेः मन पुनर्दावति चेत् सत्पदे तत्कर्म निष्कारमभिप्सतम् हरेर्गुणानुवादः खलु सत्त्वभावनः अदिनमापणयत् तदा शेषाघनिष्कृतम् यदसव भगवन्नाम म्रियमाण समग्रहीत् सांगीत्यं पारिहास्यं वा स्तोभं हेरणम् एव वा वैकुण्ठनामग्रहणम् अशेषागहारं विदुः परितस्खलितो भक्तः सन्तष्टसप्ताहः हरि इत्यावशेनः पुमानार्हदियातनां गुरुणां च लघुणां च गुरुणे च लघुणे च प्रायश्चित्तानि पापानां ज्ञात्वक्तानि महर्षिभिः दैस्तान्यकानि पूयन्ते तपोजपादिभिः नाधर्मजं तत्र दयम तदावेशाङ्कृसेवया उत्तमश्लोकनाम यत् सङ्गीतितमहं पुंसो दहे देतदेतानः यदा कथं विद्यतममुपयुक्तं यदृच्छया अजानताप्यात्मगुणम् कुर्यान् मन्त्रो अप्युदाहृतः श्रीशुवाच दयनम स्वविनिर्णयः धर्मं भागवतं तवः तं याम्य भाषा निर्मुच्यः विप्रं मृत्योरमुमुचन्ने इति प्रत्युदिता याम्यः तोदा यात्वा यमान्तिके यमरक्ते यदा सर्वम् आशचक्षुरादिन्तम् तुजभाषात् विनिर्मुक्तो कद्भिः प्रकृतिं गतः भवन्ति सरसा विष्णुः किङ्करान् दर्शनोत्सवः तम विवक्षमभिप्रेत्य महापुरुषकिङ्करः सहसा पश्यतस्तस्यः तत्र अन्तर्ततिरे अणक अजामिलाप्यदाकर्ण्य तोदानाम यमकृष्णयोः धर्मं भागवतं सत्यं त्रैवेद्यं च गुणाश्रयं भक्तिमान् भगवत्याशु माहात्म्यं श्रवणात्तरिः अणुतापः महानासीत् स्मरदो अशुभमात्मनः अहोमे परमं कष्टम् अभूत अभिजितात्मनः येन पिप्लाविदं ब्रह्म वृषल्यां जायता आत्मना लिङ्गमाभिकर्षितं सद्भिदुष्कृतं कुलगज्जलम् हित्वा बालं सदिं व्यो अहम सुरावम असदिमहम दत्तावणादो पितरः नान्यवन्त तपस्विनः अहो मयादुनः त्यक्ता वकृतज्ञेन अहो मयादुनः त्यक्तौ अकृतज्ञेन नीचवत् सोऽहं व्यक्तं पदिष्यामि हि नरके बोध वृषधारणे धर्मज्ञकामिनो यत्र विन्तन्ति यमयातनः किमिदं स्वप्नाहोस्मित् साक्षात् दृष्टमिहाद्भुतम् भयादः अत्यदे ये मां व्यक्तर्षन् पाशबाणयः अददेः क्व गतः सिद्धश्चारुदर्शनः यमोचयन्नियमानं
मेमोशयन्नीयमाणं तत्तः पाशैर् अधोपवः अधा विमेहे दुर्भगस्य विबुधत्तमदर्शने विविधव्य मङ्गलैः वेदात्मंस हेनात्मा मे प्रसिद्धति अन्यथा म्रियमाणस्य नासुचैर्वशलीपतेः वैकुण्ठनामग्रहणं जिह्वः भक्तिमहार्हति क्वचाहं विदवः पापब्रह्मक्षनिर्वत्रवः क्वचः नारायण इत्येतत् भगवन्नाम मङ्गलम सोऽहम तथा बोधयदिष्यामि यदा चित्तेन्द्रियाणि रः यदा नभो यः आत्मानमन्ते तमसि मज्जये विमुच्यतम बद्धभावेत्य कामकर्मजम सर्वबोधशोरशान्तमैत्रकर्ण आत्मपान्य मोचीग्रस्तमात्मानं योषर्मय्य आत्ममायया विक्रीडितः यदि यैवाहं क्रीडां मृगैवातमः ममहमिति देहादव हित्वामित्यार्थमदीर्मदिम दास्यमण भगवती सत्यं तत्कीर्तनादिभिः शेषोवाच इति जातसनिर्गतः क्षणसंज्ञेन साधुषु अङ्गत्वारमुपेयः मुक्तसर्वाणुपन्तरः स तस्मिन् देव सतनासीनः योगमाश्रितः प्रत्याहृदेन्द्रियक्रामो वियोजमण आत्मनि ततो गुणेभ्य आत्मानमभिज्यात्मसमाधिनः योजः भगवद्धाम्नि ब्रह्मण्यनुभवात्मनिः यस्योवारदति तस्मिन् अत्र क्षेत्रपुरुषान् पुरुषान् पुरः उपलप्योपलप्तान् प्राक्पवन्ते सरसत्वजः हित्वा कलय वरन्ते गंगायां दर्शनादनो सत्यस्वरूपं चक्रुहे भगवत् पार्श्ववर्ति नाम सागम्बिकाय स विप्रह महापुरुषगङ्गिरिः हैम विमानमारुह्य ययो यत्र श्रियपदिः येष एवं सह विप्लावित सर्वधर्मा दास्यापदि पदितः गर्ह्यकर्मणा निवाद्यमानः निरहे हतव्रतः सत्यविमुक्तः भगवन्नाम कृष्णने नाद परं कर्म निबन्धकृतलम मम क्षतं तेत्त पदानि कीर्तनात् न यत्पुनः कर्मसु सज्जते मनः रजस्तमप्यं करणम सप्तदोन्यता एवं परमं कुख्यमितिहासम् अगापहं शृणुयात् सत्या युक्तः पश्यश्च भक्त्यानि कीर्तयेत् न वै स नरकं याति नेक्षितो यमकिङ्करिः यद्यप्यमङ्गलः मत्यः विष्णुलोके महीयते म्रियमाणो हरेर्नामः गृह्णन् पुत्रोपचारितम् अजामिलाप्यकात्ताम किं पुनः सत्यया गृह्णन् श्रीहरे नमः शरणं नमः गोपिकाजीवनस्मरणं गोविन्द गोविन्द अथ तृतीयोऽध्यायः राजवाचार्य संजयते भास्वपडोपवर्तितं प्रत्यह किं दान प्रति धर्मराजः एवं हदज्ञो विहदान् मुरारेर्नैदेशिकै यस्य वशे जनो यमस्य देवस्य न दण्डपङ्कः उदच्चारणस्य श्रुतपूर्व आसीत् एतन्मणे पृच्छति लोकसंशयम् अहेत्वदन्य इति मे विनिश्चितम् श्रीशुकोवाच बृहत्पुरुषैराजनिकस्यां या पदिहदोत्यमाः पदिं विज्ञापयामासुत्यमं संयमने पदिं यमदुतौचुः पदिसन्देहशास्त्रः देवलोकस्य विप्रभो त्रैविध्यं कुर्वतः कर्मः बलाभिव्यक्तहेतवः यदि स्योर्बहवो लोके शास्त्रारः दण्डमदारिणः कस्य साधं न वा कस्य मृत्यश्चामृतमेव वा किन्तु शास्त्रबहते स्यात् बहुनामिक कर्मिणां शास्त्रत्वम् उपचारो हि यतः मण्डलवर्तिनां शास्त्रत्वम् उपचारो हि यतः मण्डलवर्तिनां अधस्तं येह बोधनमस्य स्मरणमादिश्वरः शास्त्रः दण्डधरो दृढम शुभाशुभ विचेतनः तस्य देवे कथो दण्डः न लोके वर्तते अधुना चतुर्भिरात्पुतैः सिद्धिराज्ञा देवी प्रलम्बिता नियमानं दवादेश अस्माभिर्यातनागृहान् यमशयन पातिकिनं मत्स्यत्वा पाषाण प्रसख्यते तांस्ते वेदमिच्छामो यदि नो मञ्जसे क्षमम नारायण इति अभिहिते मा पैः इत्यायुर्त्रदम शिशुकोवाच इति देवः स पृष्टः प्रजा संयमनो यमः नारायण इत्यभिहिते मा बैः इत्यायुर्त्रदम शिशुकोवाच नारायण इत्यभिहिते मा बैः इत्यायुर्त्रदम शिशुकोवाच इति देवः स पृष्टः प्रजा संयमनो यमः प्रीतस्वतान् प्रत्याह स्मरण पादाम्बुजं हरेः यमोवाच परो मलञ्ज जगतस्तस्तुषश्च होदं प्रोदं पडवत्यत्र विश्वम् यदं सदास्यः स्थितिजन्मनाशः नश्यतवत्यस्य वसे च लोकः यो नामभिर्वाचैः जनान् निचायं पत्नादि तन्त्यामिव तामभिर्गाः यस्मै बलिं तैमहे तामकर्मः निबन्तवत्तश्चकृता वहन्ति अहं महेन्द्रऋतुः प्रचेतः सोम अग्निरीश पवनार्कः विरिञ्चः आदित्यविषवे विश्वे वसवहाद साम्यसाध्य मरुद्गणः रुद्रगणः ससित्ताः अन्यशय विश्वसुजो अमरेश पृक्पादिको अस्पृष्टरजस्तमस्काः यस्यैहिदं
न विदुः स्पृष्टमायः सत्त्वप्रधान अभिकिम तदन्ये यं वै नः गोभिर् मनसा सुभिर्भः हृदागरः वासुप्रदो वचक्षते आत्मानमन्तर्हृदि सन्दमात्मनां चक्षुर्यदि वा कृतयस्ततः परम चक्षुर्यदि वा कृतयस्ततः परम दास्यात्मतन्त्रस्य हरिरधिसितः परस्य मायाधिपतेर्महात्मनः प्रायनिर्दूतः योभिः मनोहराचरन्ति तत्रैव गुणस्वभावः बोधानि विष्णुः सर्वपूजितानि दुर्दर्शलिङ्गानि महत्पुदानि रक्षन्ति तद्भक्तिमद परेभ्यः मतश्च मत्यानतः सर्वतश्च धर्मं तु साक्षात् भगवत् प्रणीतम् न वै विदुर्षयो नापि देवः न सिद्धमुख्यः असुरा मनुष्यः कुतश्च विद्याधरचारणादयः स्वयंपूर्णार्थसम्भवो कुमारकमिलो मणुः प्रह्लादो जनको भीष्मो बलिर्वैयासिकिर्वयम् पादशेते पिता विजानीमहो धर्मं बाहुपदं पडाः पोष्यमशत्तुर्बोधम यं ज्ञात्वामृतमश्नुते एतावनेव लोकास्मिन् पुंसां धर्म परस्परः भक्तियोग भगवतिः यन्नाम ग्रहणादिभिः नामोच्चारणमाहात्म्यं हरे पश्यत पुत्रकाः अजामिलोऽपि येनैव मृत्युपाशात् तमुच्यते एतावदाळम् अगर्निर्करणाय पुंसां सङ्गीतं भगवतो गुणकर्मणाम्नां विकृष्य पुत्रमहवान् यत्तजामिलोऽपि नारायणेति म्रियमाण इयाय मुक्तिम् आयन वेद तैतं न महाजनः अयम देव्यः विमोहितमधिर्पत मायुयालम त्रय्यां जडीकृत मधुपुष्पितायां वैतानिके महदि कर्मणि युज्यमानः एवं विमृश्य सद्योः भगवत्यानन्तः सर्वात्मना विदधते खलु भावयोगम् देवेन दन्तमर्हन्त्यत यत्यमीषां स्यात् पादकं यतदपि हन्ति हुरुकायिकावादः दे देवसिद्धपरिगीत पवित्रगाथा ये सातभः समत्रुष भगवत्प्रपन्नः तान्नोपसीदत हरिकथया अविगुप्तान् नैषां वयं न च वय प्रभवामदण्डे तान् आणयत्वम् असुदो विमुखान् मुखन्त पादारविन्त महरन्तरस असतजश्रम यस्कञ्चन हे परमहंस कुलैरसक्त्य हि जुष्टात् गृहे नरयवत्मणि बद्धदृष्टान् जिह्वाण भक्ति भगवद् गुणनामधेयं चेतस्य न स्मरति तच्चरणारविन्दं कृष्णाय नो नवदयच्चर एकदावि तान् आणयत्वम् असुदो अखद विष्णुकृत्यान् तक्षम्यदं स भगवान् पुरुष पुराणो नारायण स्वपुरुष यत् असत्कृतं नः स्वाणामहोन्न विदुषम रचिताञ्जलीनां शान्तिर्करीयसे नमः पुरुषाय भुम्ने तस्मात् सङ्कीर्तनम् विष्णु जगन्मङ्गलमहं महदामपि गौरव्यः विद्यैकान्तिक निष्कृतिमे शृण्वतां गृणतां विद्यान उत्तमानि हरिर्मुखो तदा सुजातया भक्त्या सुत्येनात्मा व्रतादिभिः कृष्णाङ्ग्रि पद्ममतुलिन् न पुनर्विशिष्ट माया कुलेश्रमते वचनावहेषु कृष्णाङ्ग्रि पद्ममतुलिन् न पुनर्विशिष्ट माया कुलेश्रमते वचनावहेषु अन्यस्तु कामहद आत्मरजस् प्रमाष्टुमीहेत कर्म यदि एव रजः पुनः स्यात् एतं स्वपत्रकरितम भगवन् महित्वं संस्मृत्य विस्फितधियो यमकिङ्करास्ते नैवाच्युताश्रय जलम प्रतिसङ्गमाणा द्रष्टुं च पिप्यदीय तदप्रभृति स्म राजन्य इतिहासमेव गुह्यम भगवान् कुम्भसम्भवः कथयामास मलयासीनो हरिमर्चयन् इति श्रीमद्भागवते महापुराणे इतिहासमेव गुह्यम भगवान् कुम्भसम्भवः कथयामास मलयासीनो हरिमर्चयन् इति श्रीमद्भागवते महापुराणे पारमहंस संहितायां षष्ठस्कन्धे यमपुरुष संवादे तृतीयो अध्यायः यमपुरुष संवादे इति श्रीमद्भागवते महापुराणे पारमहंस संहितायां षष्ठस्कन्धे यमपुरुष संवादे तृतीयो अध्यायः इति श्रीमद्भागवते महापुराणे पारमहंस संहितायां षष्ठस्कन्धे यमपुरुष संवादे तृतीयो अध्यायः श्री हरे नमः शर्म नमः गोपिका चरण स्मरण गोविंद जय जानकांत स्मरण जय जय राम राम आंजनेय स्वामी की जय கொஞ்சம் இடைவெளி விட்டு பாடிடலாம் அப்புறமா ராம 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 सीतापदे राम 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 श्री राम नाम संगीतम की जय श्रीमद भागवत भगवान की जय आंजनेय स्वामी की जय राम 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 கொஞ்சம் இடைவெளி விட்டு நம்ம பாராயணம் பண்ணலாம் ராம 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 ராம